ओम नमो भगवते वासुदेवाय। सप्तषष्टितमोऽध्याय श्रीराजोवाच भूयोऽहं श्रोतुमिच्छामि रामस्याच्युतकर्मणान्तस्य परमेश्वरीजन्यत्कृतवान् प्रभु। श्रीशुकवाच नरकस्य सकाकस्य द्विविधो नाम वानरः सुग्रीवसुजीवसुतो भ्रात्रामेन्द्रस्य वीर्यवान् सत्यसोपचितं कुर्वन् वानरराष्ट्रविप्लवं पुरग्रामकरान् घोषान् दहन् मन्युत्सृजन् क्वचित् स शैलानत्पाट्यतीर्थेषान् समचूर्णयतानर्थान् सुतरामेव यत्रास्ते मित्रः हरिः। क्वचित् समुद्रमध्यस्थो दोर्भ्यामुच्छप्य सज्जितं तेषां नागतप्राणवेलाकुलानमज्जयत् आश्रमान् विषमुख्यानां कृत्वा भग्नवनस्पतीन् आदूषयच्चक्रन्मुद्रीरग्निं वैतारकान्थलः पुरुषान् दिवशतदृप्तक्ष्माभृद्रोणी गृहासुह निक्षिप्य चाप्यधाक्षेदेशस्कारी विकीटकम् एवं देशां प्रकुर्वन् दर्शयश्च क्लस्त्रयः सुप्त्वा सुरतं गीतं गिरिं देवतकं देव तत्रावश्यते नामं दुष्कर्मादिनां सुदर्शनीय स्रवाङ्गवलनायूतमध्यमं कायन्तं वारुणं पीत्वा मदविहुललोचनं विभ्राजमानं पुरुषाप्रवादहीनं दृष्ट्वा शाखामृगशाखामारुह कम्पेन्द्रमाञ्चक्रे किला किला शब्दमात्मानं सम्प्रदर्शयन् तस्य धाष्टं कपेर्वीक्ष्य तरण्यजातिचापलाः हास्यप्रिया विजयसुर भवदेव परिग्रहाता हेदया यामास कपिर्भुक्षे भुक्षेपे सम्मुखादिभिः दर्शयन् सुगतं तासां रामस्य जनिरीक्षता ताम्रावणाप्रहृतबलः प्रहृताम्रः समञ्चट्टग्रावाणं मधुराकलशं गभीः कृत्वा हेदयामास तस्त्वं गोपयन् हसन् निर्विद्यं क्लहं दृष्टो वासान् स्यास्पालयद्बलम् तदर्थकृत्य बलवान् प्रचक्रे मदद्भुतः तं दस्यावर्यं दृष्ट्वा देशाश्च तदद्भुतान् कृत्योमुसलमादत्तं हरं चार्यघांसयात्मिदोऽपि महावीर्यशालमध्यं पाणिना अविद्यतरसातेन बलं वर्धन्यताडयत् तन्दो सङ्कर्षणो मूर्तिपतन्तमचलो यथा पदचक्राबलवान् सुनन्देनाहनच्चतं मुसलाहतमस्तस्कविरेधिरक्तधारया गिरिर्यथा यनिकया प्रहारं नानचन्त्यन् पुनरन्यं समच्छप्य कृत्वा निष्पत्रमोजसा तेनाहनस्य संवृद्धस्पन्दबलः सिद्धार्चनार्थदोन्येन वृषाजग्ने तं चापि सिद्धार्चनदेवं युध्यन् भगवता भग्ने भग्ने पुनः पुनः कृष्य सर्वतो वृक्षान्निर्वृक्षमकरोद्वनं ततो मञ्चशिलावर्षं बलस्योपरिमाश्रितः तत्पुतर्वं चूर्णयामास लीलयामसलायुधः सबाहुदारसङ्कासं वृष्टिकृत्यविश्वराः साध्यरोहि पत्रं ताभ्यां वक्षशरूरुजत् यादवेन्द्रोऽभिदं दौर्व्यां दत्तामसुलदाङ्गुले जत्वा सोपदरुद्रं गमन् चकम्पेतेन पददाष्टङ्कसवनस्पति पर्वतकुशार्दूल वायुनादविवात्मसेजय शब्दसाधुसात्विकजाम्बरे सुरशब्दमनेन्द्राणमासीत् संवर्षणाम् एवं निहत्यध्वजं जगदभ्यधिकरामहं संस्तूयमानो भगवान् जनेषु प्रमावशदिशृण्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धोत्तरार्धे द्विविधनामसप्तषष्टितमोऽध्यायः राधागोविन्दचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरिर्योऽयं कीर्तयेदन्महं नरसङ्कल्पात्तस्य शक्तिर्निशयामि परमामृते। ओम नमो भगवते वासुदेवाय। अष्टादशतमोऽध्यायः श्रीशुकवाच दुर्योधनसदाम्राजं लक्ष्मणां स्मृतिञ्जय स्वयंवरस्तामहरजाम्बोजाम्बतीसुतः पौरवाकृतां ऊर्जदुर्विनीतो यमकर्कदर्भकृत्यन कन्यामकामाहरतुलात् पत्नीदेवं दुर्विनीतं किं कृष्यं दुर्ष्णया ये स्मत्प्रसादभरितां दत्तां न विन्यते महिं निगृहीतं सुतं श्रुत्वा यज्ञेष्यन्ति विष्णयः भग्नदर्भासमयान्ति प्राणाय वासुसंयता इति कर्णसलभूरिर्यज्ञते दशयोधनः साममारिभेबद्धं कुर्वृत्तानुमोदिता दृष्ट्वान्धावतः शामोधातराष्ट्रं हार्धः प्रणीविरजरं चापं तस्थो सिंहवेगलः तं ते तदक्षवा क्रुद्धः तिष्ठतिष्ठेति भाषणः आसादितं नो वाणी करुणाकर्ण्यसमाकरन् सोऽधुविद्यकुरुश्रेष्ठगुरुभिर्यतिनन्दनः नामृष्य तदजन्तार्चन्त्यार्भः संघक्षत्रमेव विस्फुर्जितं जापं सर्वान्नुव्यादसायके करणादीं शुणद्राज्ञेन स्थावद्विनियोगकृता तदभिश्चतरोपाहानैकेकेन सारथिं मतिनश्च नैश्वासास्तस्य तत्ते विभूयन् त्वं ते दुर्वृतं चक्रश्चत्वारशत्रोहयानेकस्तदार्थं जग्ने चच्छेदान्यसरासनं तं मध्वा प्रतीकृत्य कृच्छ्रेण कुरवो युधि कुमारं शिष्यकन्यां च सुपुरं जैनोऽभिशं तत्श्रुत्वारार्धोऽप्येन राजन् सञ्जातमन्यवः कुर्वन् प्रत्युत्तमं चक्ररथुसेन प्रचोदिताः सान्त्वयित्वात्मान् रामः सन्नद्धान् ऋषिभङ्गजा कृष्णभङ्गवान् नैचत्पूर्णां श्रीणां कलिं कलिमदाभः जगामास्त्रपुरं रथेनादित्यवर्चसा ब्राह्मणे कुलवृद्धेश्च वृतश्चन्द्रभद्रहे गत्वा गजाभयं राम गायो वनमास्थितः मध्वं प्रेषयामास धृतराष्ट्रं भुवत्स्यासो विवन्द्यां कावत्रं भीष्मं द्रोणं ज्वारिकं दुर्योधनं च विदपद्राममागतमब्रवीते प्रीता समाकर्ण्य प्राप्तं रामं स्वयत्वं तमर्चयत्वामेव सर्वे मङ्गलपाणया तं संयम्य धान्यायं रामर्घं च निवेदयत् तेषां एतत्
प्रभावज्ञ प्रणेम सुसावरं बन्धुं कुशलिनः सत्ता पृष्ठास्य मनावयं परम्परा मथोराम भवाशे कुशलमजा ओकृसेन च देवेषु यत् आज्ञापयत् प्रभु तदव्यग्रहणादि असुत्वा परध्वं विलम्बितं यद् यूयं भवस्वेकं दत्त्वा धर्मेण धारुकम् अवग्नितानुतन्नश्ये बन्धूनामैककाम्या वीर्य शौर्य बलोन्नद्धम् आत्मशक्तिसमन्वितः पूर्वो बलदेवस्य न संयोजु प्रचोदिता अहो महच्चत्रपदं कालगत्या दुरत्या आरुक्षक्तिपानद्वेषलोपप्रचेतम् एतयोरैकसम्बन्धाश्रय शय्यासनासनाः प्रश्नैस्तुल्यतामीत अस्मत्सत्त्वनिर्वासनाः चामरव्यजनरे शङ्करमात्मपत्रं च पाण्डुरम् कीटमासनं सय्या भञ्जन्ति स्मदुपेक्षया अलं यदुरां नरदेवलाञ्छनेनादो प्रदीपेक्षणेनामावृतं योऽस्मत्प्रसादो भजता हि यादव आज्ञापयन्ति जगत्प्रभावदापदबन्धोऽपि गुरुभिर्भीष्मद्रोणादिभिः अदत्तं वरन्दीरसिंहकृष्णविवरणः श्रीशुकवाच जन्मबन्धुश्रियोनिद्धपदास्ति भरतर्षवा आस्थाप्य रामं दुर्वाच्यमसभ्या परमावशन् दृष्ट्वा करुणां दोषील्यां श्रुत्वा वाच्यानि चाच्युता अवोचकोपसंहृत्य दुष्प्रेक्षः प्रसन्नो नूनं नानं नवनद्धा साध्यन्यक्षन् प्रसादवत् येषामि कुसुमदण्डवशोनां प्रगुणो यथा अहो यदुंसुसंरब्धां कृष्णं च कृतं शनैः सांत्वयित्वा मेतेषां समयच्छान्यागतः तामे बन्धुमतया कलहावृताकला तन्मावज्ञा महदुर् भाषां मानिनो ब्रुवन्नो कृतेन किला विभुर्भोधु कृष्णेन्द्रकेश्वर चक्रादयो लोकपाला यश्च देशानुवर्तिनः सुधर्माकर्मतीयेन परिजातो ब्राह्मणपाणि मध्यदेयो शनकिलाध्यासनारणः यशवादेवं साक्षात् श्रीरूपास्तेश्वरीनः सदारति किलश्रीसु नरदेव परिच्छदा यस्यां नृपङ्कजरजो किल लोकपाले मत्यो मौल्योत्तमेतमुपासत सततीर्थतीर्थं ब्रह्मावरोहमपि यस्य कलाकलाया स्वैश्चोद्वहेमचरमस्य नृपासनं त्वा मञ्जते कुरुवर्धत्तं भूखण्डं विष्णुयाकिलपानकलवयं स्वयं तु कुरुवासरः आवैष्णवमत्तानां सत्तानामपाणिना आसम्बन्धगरुक्षकसेनानुभासदा आद्यनिष्कोरं पृथ्वीं करिष्यामि तमक्षद गृहीत्वा नमस्तस्तु धन्यभजगत्रयं लाङ्गलाग्रेटनगरमद्भुत्यागजाय भुजकृत्संगायां प्रयाहर्षुनिमर्षतः जलयानगागूर्णं गङ्गायां नगरं वदन् आकृष्यमाणमालोक्य गौरवाजातसम्भ्रमाः तमेव शरणं जग्मुः सकटं वजिजीवशुभसलक्ष्मणं पुरस्कृत्य सामं प्राञ्जलयप्रभं राम रामाग्नाधार प्रभावं नवदामदे मूढानां न बुद्धीनां चन्द्रमरीषितकृभाव सत्योत्पत्तिव्यानां त्वमेको हेतुप्रणाश्रया लोकान् पीडितकानीश पीडितस्य वदन्तिः त्वमेव मूर्तितमनन्तलीलया भुवन्दनं जगुर्षिदास्नमोदनन्ते च स्वात्मनिरुद्धविश्वश्रेष्ठस्य पुरुषस्य माडा ओपस्ते कृतशिक्षार्थं निर्देशान्यचमत्सरान् विप्रदो भगवान् सत्त्वं सतिपालनतत्परः नमस्ते सर्वभूतात्मन् सर्वशक्तिधराभ्या विश्वकर्मा नमस्ते स्तुत्वं भयं शरणं गताः श्रीशुकवाच एवं प्रपन्ने संविघ्नदीपमाणाय नैपलै प्रसादितासनं ब्रह्ममावेष्टिक्तमयं ददौ दर्योधनापारिबन्ध पञ्जरान् दशष्टिहायनान् ददौ च द्वादशतान्येतानि तरङ्गमानघानां षट्सहस्राणि कात्मानां सूर्यवर्तितां दासीनां दशकण्ठीनां सहस्रं धृतवत्सलः पदैर्विद्युत तत्सर्वं भगवान् साधुदर्शवा सप्तसहस्रमचागात् श्रीयद्वीरवृन्दता तथा प्रविष्टविवरम् हलायुधा समेत्या बन्धो नरक्तचेतसा स्वसंसर्वं यदुभङ्गवानां मध्ये सभायां कुरुषुस्वचेषदा मध्यापि च ब्रह्मेत सूचयद्रामविक्रमं समन्नतं दक्षिणतो गङ्गायां न दृश्यते यजेष्वभागवते महापुराणे पारंसा संहितायां दशमस्कन्धोत्तरार्धे हस्तिनापुरकर्षणरूपसङ्कर्षणो विजय संकर्षणविजयो नाम अष्टाशीतितमोऽध्यायः श्री आधारगोविन्दचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमागतिम् ॐ नमो भगवते वासुदेवाय पुनसप्तमोऽध्यायः श्रीशुकवाच नरकं नियतं श्रुत्वा ततोद्राहं जीवसुधां निष्ठिनेकनिर्णीनं तद्दृक्ष्य श्मशानार्धः चक्रम्पदे तदेकेन वपुषाय कपत्पृथगृहेषु दृष्टसहस्रं स्त्रियैकदावहत् यत्युत्सुकृतावतं देवर्षि दृष्टुमागमत्पुष्पितो भवनारामविजालीपुरनावताम् उत्पुल्लेन्द्रिब्राह्मोजकल्भारोद्मुदोत्पलच्युतेषु सरस्वच्चे कुहितां हंससारसै प्रासादरक्षैर्नवभिर्दुष्टास्फाटिकराजगै महामरगतपक्षी स्वर्णरत्नपरिच्छदै विभक्तरत्यापतरत्पुरापणे शालासभाभिरुचिरां स्रादै संसक्तमार्गानं गणवीतिदेहलिं पदत्पताका ध्वजवारितातपं तस्यामन्तपुरं श्रीमदर्चितं सर्वदृष्णवे हरे शोकशलं यत्र दृष्टाकार्षेण दर्शितं तत्र षोडशविंशतिः सहस्रे स्मलङ्कृतं विवेशैकतमं गौरी भक्तीनां भवनं महत् विष्टाभ्यं विक्रमस्तम्भैर्वेदुर्यफलवत्तमे हङ्गणीनमैर्गत्या च तत्त्वशा वेदानैर्निमितैर्दृष्टा भक्तादामलं विभेदान्तेरासभयङ्केन मन्यत्तुनुपरिस्थितैः दासी कृष्णकण्ठे सभासोपरिलङ्कृतं
वेशकंचकोष्णी सहस्रमणिकुण्डले रत्नद्वी रत्ना प्रदीपनकरद्युतिवे विनस्तध्यान्तं विचित्रप्रदेशकण्डिनं नर्तन्ति यत्र वेदाकृतमक्षे निर्यान्तमेक्षुमनुबुद्धयं नदन्ता तस्मिन् समानमणरूपवेश्वदेश दासी सहस्रजयानसमं गृह्णा विप्रोददर्शनमरद्विजनेन कृत्वा दण्डेन सातुतपतिं परिवीर्यन्त्र्या तब संनिरीक्ष भगवान सरस्वती श्री वर्यं गदधर्म प्रदाम वरिष्ठ आनम्य आदयोगरं सरसागरे विकटुष्टेन साञ्जले रवि विशदासने स्वे तस्यावनित्यचरणो तदसुमना बिब्ध जगद्गुरो विस्तां फलहि ब्रह्मण्यदेवनीयगुणनामयुक्तं तस्यैव यच्चरणसोचविशेषतीर्थं सम्पूज्यदेव ऋषिवर्य वशीपुराणो नारायणं नरसगो विधिमोदितेन वाण्याविवास्य मृत्यामृषयमृतविष्टयातं प्राह प्रभो भगवते करवामहे श्रीनारदवाच दैवाभूतं द्वैतुः त्रिलोकनाथे मैत्री जनेश नरेश नमः निःश्रेयसाय जगत्संरक्षमाणां स्वेदावतारुर्गाय वदाम सुष्ठु दृष्टं तवाङ्ग्रियोगलं जनतापवर्गं ब्रह्मादिभिर्हृदिविचन्द्रमगाधबोधे संसारकूपपतितोत्तरणावलम्बं ध्यायश्च रामानुग्रहाण यथास्मृतिस्यात् ततो अनुदावशक्तिहं कृष्णपत्न्यासनारद योगेश्वरेश्वरस्याङ्गं योगमायाभिवत्स्या दिव्यन्तमक्षे सत्रापि प्रियाचत्वेन च पूजितप्रिया भक्त्या प्रत्युत्थानसाध्वी विष्टिश्चावदशेवाशो कदा यातो भवानिनि क्रियते किं न पूर्णानाम् अपूर्णैरस्मदादिभिः अथापि भूयिनो ब्रह्मन् जन्मे तच्छोभनं गुरु सदस्मितवत्थाय तूष्णीमन्यजगाग्रहं तत्रापि दष्टगोविन्दं लालयन्तं सदाशिवं ततोऽन्यस्मिन् गृहे पश्यन् मज्जनाय कृतोद्यमं द्विहन्तं देवतानाग्नि निजन्तं पञ्चभिर्मुखैः वयन्तं जानकापि भञ्जानमवशेषतं क्वापि संध्यवासीनं जपन्तं वाक्यतं एकत्रिजासरमभ्यां चरन्तं स्वप्नसस्वैर्गजैरथै क्वापि भजरन्तं मदाग्रजं क्वचिच्छयानं पर्यन्ते स्तूयमानं च वन्दिभिः मन्त्रयन्तं च कस्मिंश्चिन् मन्त्रिभिश्वद्वाद्भिर्क्रीडातं क्वापि पारमख्याबलाब्धं कुत्रचित् स्फुजमख्येभ्यो दत्तं गासुलं कृता इतिहासपुराणानि शृण्वन्तं मङ्गलानि च सन्तं नाशकथया कदाचित् प्रिया गृहे क्वापि ध्रुवं सेवमानमर्थकामो कुत्रचित् ध्यायन्तमेकमासीनं पुरुषं प्रकृते परं सुसुषन्तं गृहं क्वापि कामे भोगे सपर्या भगवन्तं विग्रहं देशे सन्तं चान्यप्रकेशव पुत्राभेश रामेण चिन्तयन्तं सदाशिवां पुत्राणां धैत्राणां च काले विद्युपदयमित्यापनं दारे वरे स्तुत्रश्री कल्पयन्तं विभूतिभिः प्रस्थापनोपानयनेन पत्नीनां महोत्सवान् वीक्ष्य योगेश्वरेशस्य येषां लोकाभिः स्मरयन्तं सकलान् देवान् काव्येन्दुप्रजते पूर्दयन्तं प्रजधर्मं भूपराममठादिभिः चरन्तं प्रज्ञां क्वापि हैमारुगीसन्धवं अनन्तं गतवशं वेद्यां परितं यद्वङ्गवे अव्यक्तलिङ्गं प्रकृतिशुद्धः परग्रहादिषु क्वचिच्चरन्तं योगेशं तत्तद्भावभुत्सया असौभाजनजेकेशं नारदाप्रसन्नविद् योगमायुधम्बीच भानो श्रीशोगतिं वेदामयोगमायास्ते तत्पुरुषाभिमायनां योगीश्वरात्मनिर्भाता भगवत्पादनसेव्या अनुजाने मां देवलोकास्ते यशदा प्रदान परिणामितो गायं गीनां भुवनपावनीं श्रीभगवानुवाच ब्रह्मन् धर्मस्य वक्तारं कर्तारतमुदिता तत्शिक्षयन् लोकममहास्तदा पुत्रमातदा श्रीशुकवाच त्याजनन्तं सुन्दरमान् पावनान् गृहमेधनां त्वमेव स्वर्गगेहेषु सन्तमेकं ददर्शः कृष्णस्यानन्दवीर्य श्रीयोगमाया महोदयं हृदयश्चार्षविभूद्विस्मृतो जातभवतुकः इत्यर्थकामधर्मेषु कृष्णेन सद्यतात्मना सम्यक् समाधिता प्रीतस्तमेवानुस्मरण्यो एवं मनुष्यपदवीमनुवर्तमानो नारायणो किलरूपाय गृहीतशक्तिरेवेन्द्र षोडशसहस्रवराङ्गनानां सप्रीडसौरतन्वीक्षणः सुदुष्ट जानीय विश्वपरिवर्भवरद्देवेतु कर्माण्यनन्यवश्याणि हरिश्चकार यस्त्वङ्गकाय दशनोऽस्ति नमोदते वा भक्तिर्भवेत् भगवती युगवर्गमार्गे जिष्णुधागत महापुराणे पारंसंहितायां दशमस्कन्धोत्तरार्धे कृष्णकार्यसदृशं नामैकोनसप्ततमोऽध्यायः श्रीराधा गोविन्दचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्धं नर सङ्कल्पास्तस्य सत्यन्ति स याति परमां गतिम् ॐ नमो भगवते वासुदेवाय सप्ततमोऽध्यायः श्रीशुकवाच अथो शिष्यप्रवृत्तायां कपटान्कुलिदोषवं गृहीतकण्ठ्यपदभिर्मादव्यभिर्हातुरा व्यासर्वं कृष्णं बोधयन्ति वन्दत गायस्त्वविश्वनिप्राणि मन्दारवनवायुभिः मुहूर्तं तं दुवेदद्भिं नामृष्यगतसोमनं परिक्रमण विश्लेषात्रिवाह्यन्तर्गता ब्राह्मे मुहूर्तर्थाय बाह्यस्पस्पृश्यमाधवदद्यो प्रसन्नकर्णम् आत्मानं तमसपरम् एकं स्वयं ज्योतिरनन्यमभ्यां स्वसंस्थयानित्यनिरस्तकल्मषं ब्रह्माख्यमश्व भुवनाशयेतुभिः स्वशक्तिभिर्लक्षितभावनकृतमथा प्रदोप्यश्रमले यथाविधि क्रियाकलापं प्रधाय वासुकी चकार संध्योपगमादिसत्तमवदानलो ब्रह्मजया प्रवाक्यत उपस्थयार्कामत्यन्त दर्पयत्वात्मनाकला देवानुषङ्गतं बुद्धान् विप्रान् धेनूनां रत्नसङ्गीनां साध्वीनां मौक्तिकस्रजां भयश्रीनां दृष्टीनां
सवत्सानां सवासदां ददोरुप्यघाग्राणां क्षौमाजनतले सह अलङ्कृतविपरीतबद्धं बद्धं दिने दिने गोविप्रदेवतावृद्ध गुरुन् भूतानि सर्वसा नमस्कृत्यात्मसंवेदन मङ्गलानि समस्पृशत् आत्मानं भूषयामास नरलोकभूषणं वासोभिर्भूषणे स्वीयगद्भिस्त्रगणलेपने अवेक्षाद्यं तथादर्शं गोपशब्ददेवता कामाश सर्वर्णानां पौरान्तप्रचारणां प्रदाप्य प्रकृतिकामे प्रदोष्य प्रत्यनन्दत संविद्याकृतविप्रान् स्वक्ताम्बूलानुलेपने श्रीहदः प्रकृतिदारानपायं दत्त स्वयं तावत्सुतपानीयचन्दनं परमात्मनं सुग्रीवाद्यैर्हैरक्तं प्रणम्यावस्ततो कृतगृहीत्वा प्राणनापाणि सारथे स्तमसारोहत् सात्यक्योद्भवसंयुक्त पूर्वाद्रव भास्कर इक्षितं दपरस्त्रीणां सभीडप्रियं वीक्षते कृष्णाद्भसष्टोरगाजातः स्वहरन्मना स्वधर्माख्यां शुभां सर्वे विष्णुभिः परिवारतः प्राविशद्यन्विष्टानां न सन्त्यन् षडोर्मयः तत्र विष्णुपरमासने विभुर्भुवो सुवासकगुमो भवासयन् वृथो नृसिंहैर्यदुभिर्यदत्तमो यतोडराजदिवितारकागणे तत्रोपमन्त्रणो राजन्नानाः शिरसैर्विमोपतिष्ठं नटाचार्य नर्तक्यस्ताण्डवे मृदङ्गवीणामुरजा वेणुदालधरस्वने नन्नतो जगतिष्ठस्वस्य सुतमागतवन्दना तत्राहुर्ब्राह्मणा केचिदासीना ब्रह्मवादिनः पूर्वेषां पुण्यसदां राज्ञां च कथयन् तथा तत्रैकपुरुषो राजन्नागतो पूर्वदर्शनो विज्ञापतो भगवते प्रतिहारे प्रवेशत स नमस्कृत्य कृष्णाय परेशाय कथाञ्जलिराज्ञामाभिर्यदत्तं जरासन्दनरोधजं ये च दिग्विजयदस्य सन्नतं नयो नृपापुरुषैर्यनुद्यस्तेनास नियते द्वे गिरिव्रजे कृष्णकृष्णाप्रमेयात्मा प्रपन्नवयभञ्जना वयं तां शरणं भवभीतावटव्यः लोको विकर्मनिरत कुशले प्रमत्त कर्मान्वयं ददते भवदर्चने स्वे यस्तावदस्य बलवान् जीविताशां सद्यश्चनत्यनविषाय नमोऽस्तु तस्मै लोके भवान् जगतिना कलयापकीर्णः सद्रक्षणाय फलनिग्रहाय चान्यः कश्चित् त्वदीयमर्यादिनिर्देशमेष किं वाजनः सुकृतमिच्छति तन्न विद्मः सुप्रायतं नृपशकं वरतं तमीश शश्वद्भयेन मृतकेन धुरं वहाम यत्त्वा तदात्मनिसुखं तदनीलभ्यं पश्यामहे कृपणास्त्वमायेह तन्नो भवान् प्रणतशोकराङ्ग्रियग्मवद्धान् व्ययं च मगधा व्यवकर्मपाशात् यो भूभुजयतमतङ्गजवीद्यमेको बिभ्रत्सुरोधभवने मृगाणि भावि यो वै त्वया दुरपकृत्वदात्तचक्रभग्नो प्रदे भगवन्तमनन्तवीर्यं यत्पारलोकरतं सकृत सके द्रोणदर्पो हस्मत्प्रजारोजति नो जलतद्विदेः दूतवाचनि मकरसंवृद्धा भगवद्दर्शनकाङ्क्षणा प्रपन्नापादमूलं दीनानां संविधीयतां शशुकवाजराजदूते प्रवत्येवं देवर्षि प्रमद्यति विबुधत्वं जटाधारं जटाभारं प्रादुषासे यथारवेतं दृष्ट्वा भगवान् कृष्ण सर्वलोकेश्वरेश्वरः भवन्तदर्शिन्ना सुधरभ्यसानुगोमदा सभाजयित्वा विधवत्तासनपरिग्रहं वासेषं जयवाक्ये श्रद्धातर्पयन्मने अपेष्वदत्ति लोकानां त्रयाणामगतो भयं ननो भूयान् भगवतो लोकान् पर्यटतो गणः नहि देवतं किञ्चिल्लोकेष्वेश्वरकर्तृषु वरपृच्छामहे अस्मान् पाण्डवानां निकर्षदं श्रीनारदवाच दृष्ट्वा मया देवोशोदरतया माया विभवविश्वश्च मायिनः भूतेषु गोमश्चरस्वशक्तिभिः बन्धैर्वक्षं नवेद्भुतं तवेदं गोरतिजाधुवेदितं स्वमायेदं शक्तो नेच्छद यद्विद्यमानात्मतया भासते तस्मै नमस्ते शुभलक्षणात्मने जीवस्य संसृतो विमोक्षणं न जानतो नर्तव्यवहात् शरीरत लीलावतारे स्वसप्रतिवनं राज्ज्वलयत्तमहं प्रपद्ये अधाप्यास्काभये ब्रह्मणलोकब्रह्मणं राज्ञः पैतृष्वयेषस्य भक्तस्य च जगेश्वरं यष्टति त्वां महेन्द्रेण राजस्वेन पाण्डव पारमेष्टकामनिपतिस्तुर्वानानुमूर्तां तस्मिन् देवकृतपरि भवन्तं वै सुरादय ददक्षमसमिष्यन्ते सराजानस्य दुष्णः श्रवणात् कीर्तनाध्यानात् भूयन्ते वसायिनः तव ब्रह्मोयश्रीहरिमदीक्षाविमर्शः यस्यावरं देवीयश प्रतन्थायां भूमोचने भुवनमङ्गलदिग्विदानां मन्दाग्निभोगवतीजाधो गङ्गे निजेः चरणाभिभ्रादिविश्वं शेषवाच तत्प्रतिष्वात्मपक्षेश्वरस्य विजिगीष्या वाच वेशेऽस्मिन् भक्त्यमध्यमं प्राहेशव श्रीभगवानुवाच हीन परमं चक्षु स्वयन्मन्त्रार्थतत्त्वे तथात्र ब्रह्मनिष्ठेयं शुद्धमः कर्वामत नित्यवामन्द्रदोभरतः सर्वज्ञेनाभिमध्यमन्देशं निरसहस्रसाधाय अब्धभक्तिभाषत तेजस्विनभागवते महापुराणे पारमेश्वरं संहितायां दशमस्कन्धत्रार्धे भगवद्ध्यानविचारे सप्तशतमोऽध्यायः श्रीराधागोविन्दचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्यूयं कीर्तयेदन्मं नरः सङ्कल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्
ओम नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ एकसप्ततितमोऽध्याय श्रीशुकवाच इत्युदीरितमाकर्ण्य देवर्षिरद्धवो ब्रवीत् सभ्यानां मतमाज्ञाय कृष्णस्य च महामतिः। उद्धव उवाच यदुक्तं ऋषिणादेव साचव्यं यक्षतस्त्वया कार्यं वेत्रेष्वयेषस्य रक्षा च शरणेषणां यष्टव्यं राजसूयेन दिक्चक्रजयना विभो अथो जरासदजय उभायार्थो मतो ममास्माकं च महानर्थो ये तेनैव भविष्यति यशश्च तव गोविन्द राज्ञो बद्धान् विमञ्चतः सवेदुर्विषहो राजा नागायत समो बले बलिनापि चान्येषां भीमं स्वमबलं विना द्वैरथे सतु जैतव्यो मा शताक्षोहिणी सदा ब्रह्मण्यो वर्धितो विप्रेण प्रत्याख्याति करे चेत् ब्रह्मवेषधरो गत्वा तं वीक्षेत प्रकोदरः हनिष्यति न सन्देहो द्वैरथे तव सन्निधो निमित्तं परमेशस्य विश्वसर्गनिरोधयो हिरण्यगर्भः सर्वस्य कालस्यारूपिणस्तव गायन्ति ते विशदकर्मगृहेषु देव्यो राज्ञां सशत्रुवधमात्मविमोक्षणं च गोप्यश्च कुञ्जरपतेर्जनकात्मजाया पितृश्च लब्धशरणा मुनयो वयं च जरासन्दवद कृष्ण भूर्यार्थायोपकल्पते प्रायपाकविपाकेन तव चाभिमतक्रतु श्रीशुकवाच इत्युद्धव वचो राजन् सर्वतोर्भद्रमच्युतं देवर्षि यद्भद्राश्च कृष्णश्च प्रत्यपूजयन् प्रयाणाय भगवान् देवकी सुता भृत्यान् दारुकचैत्रादीन् अनुज्ञाप्य कुरुन् विभो निर्गमय्यावरोधान् स्वान् सुतान् सपरिच्छदान् सङ्कर्षणमनुज्ञाप्य यदुराजं च शत्रुहन् सूतोपनीतं सुरथम् आरुह गरुडध्वजं ततो रथाद्विभट साधनायकैकरालया परिवृतात्मसेनया मृदङ्गभैर्या नखशङ्खगोमृखे प्रघोषघोषितककुभो निराक्रमत् नृवाजकाञ्चन शुभिकाभिरच्युतं सहात्मजापतिमनसुभ्रतायुः बराम्बराभरण लेपनस्रजस्वसंवृता नृभेरसचर्मपाणिभिः नरोष्ट्रगो महिषखराश्वतर्यनः करेणुभिः परिजनवारयोषितः स्वलङ्कृता कटकुटिकम्बलाम्बराज्यपस्करायुरधियुज्य सर्वतः बलं बृहध्वज पटच्छत्रचामरेभ्रायुधाभरणकिरीटवर्मभिः देवांशभिस्तुमलरवं बभोरवे यथार्णभक्षुभिततिमिङ्गलोर्मिभिः अथो मुनिर्यदुपदना सभाजित प्रणम्यतं हृदि विदधद्विहाय सा निशम्य तद्व्यवसतमाहृतारणो मुकुन्दसन्दर्शननिवृतेन्द्रियः राजदूतं वाचेदं भगवान् प्रीणयन् गिरा मावेष्टदूतभद्रं मुखातेष्यामागतमित्युक्तः प्रस्तुतदूत यथावदवदन्नपान् देवी सन्दर्शनं सौरे प्रत्यक्षण यन्ममुक्षव आनर्तसौमीरमनोमरोस्तीर्त्वापनशनं हरि गिरीन्नदीरतीयाय पुरग्रां प्रजाकरान् ददोदशद्वतिं तीर्था मुकुन्दोत सरस्वतीं पञ्चालानतमत्स्याश्च शक्रप्रस्थमथागमत् तमुपागतमाकर्ण्य प्रीतो तद्दर्शनं नृणामजातशत्रुनरगात् सोपाध्याय श्रद्वता गीतबाधित्रघोषेण ब्रह्मघोषण भूयसा अभ्यासऋषिकेशं प्राणमिवादृता दृष्ट्वा विक्लन्नहृदय कृष्णं स्नेहेन बाण्डवाचिरादृष्टां प्रियतमं सस्वजेत पुनः पुनः दौर्भ्यां परिष्वज्यरमामलालयं मुकुन्दगात्रं नृपतिर्हताशुभः लेभे परां निभृतमश्रुलोचनो यस्य तनुर्विस्मतलोकविभ्रम तं मातुलेयं प्ररभ्यनिभृतो भीमस्मयं प्रियमजवाकुलेन्द्रियः यमो किरीटो च सुयत्तमं मदा प्रवृद्धबाष्पा परिरेभिरेच्युतम् अर्जुनेन परिष्यक्तो यमाभ्यां विवादितः ब्राह्मणेभ्यो नमस्कृत्य वृद्धिभ्येषेथारतः मानितो मानयामास गुरुशृञ्जयकैकयान् सुतमागतगन्धर्वा वन्दनश्चोपमन्त्रिणः मृदङ्गशङ्गापणः वीणापणमगोमुखे ब्राह्मणाश्चारविन्दाक्षं तुष्टवन्नतुर्जगा एवं श्रुद्विपर्यस्तपुण्यश्लोकसखामणिः संस्तूयमान् भगवान् विवेशालङ्कृतम्बरं संसक्तपद्मकृणाम्बदगन्धतोयै चत्रध्वजै कनकतोरणपूर्णकुम्भै मृष्टात्मभिर्नवदुकूलविभूषणस्त्रग्रन्थैर्निभिर्युवतिभिश्च विराजमानम् उद्दीप्तदीपबलिभिः प्रतिसद्मजालनिर्यातधूपरुचिरं लसत्पताकं मूर्धन्यहेमकलशैरजतोरुशृङ्गै दृष्टं ददर्श भवने गुरुराजवधाम प्राप्तं नशं नरलोचनपानमात्रमत्सुख्यविश्लुतितकेशदुकूलबन्ध्या सद्यो विसृज्य गृहकर्मपतीशतल्पे दष्टं जीवरिवत स्मरतेन्द्रमार्गे तस्मिन् सुसङ्कुलयवासुरथद्विपद्भिः कृष्णं सभार्यमुपलभ्य गृहादिरूढ नार्यो विकीर्य कुसुमैर्मनसोपगुह्य स्वस्वागतं विदधुरोस्मयवीक्षतेन ऊचु श्रियपतिनिरीक्ष्य मुकुन्दपत्नीस्तारा यथोडुपथा किमकार्यमोभिः यच्चक्षुषां पुरुषमौलिर्दारहास लीलावलोककलयोत्सवमातनोति तत्रोपसङ्गम्य पौरामङ्गलपाणयः चक्रुसपर्यां कृष्णाय श्रेणिमुख्यादेन सान्तःपुरजने प्रीत्या मुकुन्दफुल्ललोचनैः ससंभ्रमेरभ्युपेत प्राविशद्राजमन्दिरं तथाविलोक्य भात्रेयं कृष्णं त्रिभुवनेश्वरं प्रीतोन्मोत्थाय पर्यङ्का सस्नुषा परिसस्वजे
गोविन्दगृहमानीय देवदेवेशमादृतः पूजायां नाविदत्कृत्यं प्रमोदो वयतो नृप पितृश्व सर्वगुरुस्त्रीणां कृष्णचक्रे विवादिनं स्वयं च कृष्णया राजन् भगिन्या च विवन्दितः स्वश्वासंयुतता कृष्णपत्नी सर्वजा अनर्चक्मणां सत्यां भद्रां जाम्बवती सदा कालिन्दीं मित्रवृन्दां च सेव्यां नाग्नचितिं सतीम् अन्यश्चाभ्यागतायास्तु बासस्रग्मण्डनादिभिः सुखं निवासयामास धर्मराज जनार्दनं ससैन्यं सानुगामात्यं सभार्यं च नवं तर्पयित्वा खाण्डवेन वर्ण्यं फाल्गुनसंयुतं मोचयत्ताममं मयं येन राज्ञे दिव्या सभा कृता वास कतिचन्मासान् राज्ञा प्रचिकीर्ष्या वीरन्नतमारुह्य फाल्गुनेन भटे प्रतः यजश्रमधावति महापुराणे पारमसंहितायां दशमस्कन्धोत्तरार्धे कृष्णस्येन्द्रप्रस्थगमनं नाम एकसप्ततितमोऽध्यायः श्रीराधा गोविन्दचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाय। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। अथ द्विसप्ततितमोऽध्यायः श्रीशुकवाच एकदा तु सभामध्यास्ततो मुनिर्वृतः ब्राह्मणे क्षत्रियैर्वैश्ये भ्रातृवैश्यधिष्ठिरः आचार्यकुलवृद्ध्यश्च ज्ञातिसम्बन्धिबान्धवे शृण्वतामेव चेतेषाम् आभाष्येदमुवाचः। युधिष्ठिरोवाच कृतराजेन गोविन्दराजसूयेन पावनी यक्ष्मे विभूतिर्भगवस्ततसम्पादयन प्रभो त्वत्पादुके अविरतं पर्येचरन्ते ध्यायन्त भद्रनशने शुचयो गृह्णन्ते बिन्दन्ति ते कमलनाभापवर्ग माशासते यदिताशईशनान्ये तद्वयेव देव भवतश्चरणारविन्दसेवानभावमिह पश्यति लोक एष ये त्वां भजन्ति न भजन्ति तवयो भयेषां निष्ठां प्रदर्शय विभो कुरुसञ्जयानां न ब्रह्मणः स्वपरभेदमतिस्तव स्यात् सर्वात्मनः समदृशः स्वसुखानुभूते संसेवतां सुरतरोरिपते प्रसाद सेवानुरूपमदयो न विपर्ययोत्र। श्रीभगवानुवाच सम्यक् व्यवसतं राजन् भवता शत्रुघर्षण कल्याणी येन ते कीर्तिर्लोकान् न भविष्यति ऋषीणां पितृदेवानां स्वरदामपि न प्रभो सर्वेषां विभूतानाम् ईप्सितः कृतराडयं विजित्य नृपतीन् सर्वान् कृत्वा च जगतिं वशे संवृत्य सर्वसंभारान् आहरस्व महाकृतम्। एते ते भ्रातरो राजन् लोकपालां सुसम्भवाजितोऽस्म्यात्मवतां तेऽहं निर्जयो कृतात्मभिः न काश्चिन्मतरं लोके ते सा यशा श्रिया विभूतिभिर्वा विभवेद्यवोऽपि किं पार्थिव। श्रीशुकवाच निशम्य भगवद्गीतं प्रीतफल्लमुखाम्बुजा प्रात्रयन् दिग्विजयं विष्णुतेजो बृंहतान् सहदेवं दक्षिणश्यामा दिशतसहस्रञ्जय दिशि प्रतीच्यां नकुलमुदिच्यां सभ्यसाचनाम् प्राच्यां वृकोदरं मत्स्यैकैकये सहमद्रके ते विजित्वा नृपान् वीरा आजर्युदिग्भयोजसा अजातशत्रुवे भूरि द्रवेणं नृपयक्षते दृशत्वाजतं निरासन्दन् नृपतेर्ध्यायतो हरिः अहोपायं तमेवाद्योद्धवोऽयमुवाचः भीमसेनोर्जुनो कृष्णो ब्रह्मलिङ्गधराश्रयः जग्मुर्गर्वजं तात बृहद्रथसुतो यतः ते गत्वा आतिथ्यवेलायां गृहेषु गृहमेधिनां ब्रह्मण्यं समयाचेरन् राजन्या ब्रह्मलिङ्गना राजन् विद्यातिथीन् प्राप्तान् अर्थनो दूरमागतान् तन्न प्रयच्छ भद्रं ते यद्वयं मयामहे किं दुर्मर्षं तितिक्षूणां किं कार्यमसाध्युभिः किं न देयं वदन्यानां कः परः समदर्शनां यो नित्येन शरीरेण सदां गेयं यशो ध्रुवं नाचनोति स्वयं कल्पसवाच्य स्वच्छेव स हरिश्चन्द्रो यन्तदेव अच्छवृत्ति सुविर्बले व्याधः कपोतभव यद्रुपेण ध्रुवङ्गता। श्रीशुकवाच स्वैराकृतिभस्माभिस्नास्तु प्रकोष्ठेर्जाहतैरपि राजन्यबन्धनविज्ञाय दृष्टपूर्वानचन्दय राजन्यबन्धवो ये ते ब्रह्मलिङ्गानि बिभ्रति ददामि विक्षतं तेभ्यः आत्मानमभिदस्तयाम् बलेर्नु श्रूयते कीर्तिर्वितना वितता दिक्ष्वकल्मषासेश्वर्याद्वंशतस्यापि विप्रव्याजन विष्णुना श्रियं जिहीर्षदेन्द्रस्य विष्णवे द्विजरूपिणे जानन्नपि महिं प्रादात् भार्यमाणोऽपि दैत्यराट् जीविता ब्राह्मणार्थाय कुन्नर्थक्षत्रबन्धना देहेन पदमानेन नेहता विपुलं यशः इत्युदारमदेव्राह कृष्णार्जुनविकोदरान् हे विप्राप्यतां कामो ददाम्यात्मशरोऽपि वः। श्रीभगवानुवाच युद्धं नो देहि राजेन्द्र द्वन्द्वशो यदि मन्यसे यद्ध्यार्थिनो वयं प्राप्त राजन्यानान्यकाङ्क्षणः असो वृकोदरः पार्थस्य भ्रातार्जुनो येयम् अनयोर्मातुलीयं मां कृष्णं जानीहि ते रिपम् एवमावेदतो राजा जहासोच्चस्ममागतः अहजामर्षतो मन्दा युद्धं तर्हि ददामि वः न त्वया भीरुणायोत्से युधि विक्लवचेतसा मथुरां स्वपुरीं त्यक्त्य समुद्रं शरणं गतः अयं तु वयसा तल्यो नातिसत्त्वो न मे शमः अर्जुनो न भवेद्योध्या भीमस्तुल्यबलो मम इत्युक्त्वा भीमसेनाय प्रादाय महतीं गदां द्वितीयां स्वयमादाय निर्जगामपराद्भिः ततः समे खले वीरो संयुक्तापितरेतरो जघ्निर्दुर्वज्रकल्पाभ्यां गदाभ्यां रणदुर्मदौ मण्डलानि विचित्राणि सभ्यं दक्षिणमेव च चरतो शुशुभे युद्धं नटयोरिपरङ्गिणो ततश्चटचटा शब्दो वज्रनिष्पेषसन्निभ गदयो क्षत्तयो राजन् दन्तयोरिविदन्तिनो ते वे गदे भुजजवेन निपात्यमाने अन्योन्यतोऽंसकटिपाद करोरुजत्रोञ्चूर्णीं बभूव तुरुपेत्यथार्कशाके संयुध्यतोर्दुरदयोर्विदीप्तमन्वो यत्थं ययोः प्रयतयोर्गदयोर्निवीरो क्रुद्धो समष्टिप्रिय
स्पर्शेरुपष्टां शब्दस्तयो प्रहरतोरिभयोरद्वासि निर्घात वज्रपर्शस्थलताडनोत्थातयोरेवं बृहतो समः शिक्षाबलोचसो निर्विशेषमबोधयद्यमक्षीणजवयोन्नृप एवं देवर्महाराज युद्धतो सप्तविंशति दिनानि निर्गंस्तत्र स्वयद्वन्निषदिष्टतो एकदा मातुलेयं वै प्राहराजन्मृकोदरः न शक्तोऽहं जरासन्दं निर्जेतुं युधिमाधव शत्रो जन्मन्मृते विद्वान् जीवितं च तराकृतं पार्थमाप्यायन् स्वेन तेजसा चिन्तयद्धरिः संचिन्त्यार्पथोपायं भीमश्यामोगदर्शनः दर्शयामास पिटवं पाठयन्नवसंज्ञा तद्गृह्याय महासत्त्वो भीमः प्रवृत्ताम्बरः गृहीत्वा पादयोः शत्रुपातयामास भूतले एकं पादं पदाक्रम्य दौर्भामन्यं प्रगह्य सः उदतः पाठयामास शाखामिव महागजः एकपादोरुवृषणकटे पृष्ठस्तनांसके एकबाह्यवक्षप्रकुणे सकले तदृशो प्रजाः हाहाकारो महानासीन् निहते मगधेश्वरी पूजयामास तद्भीमं परिरभ्य जयाच्युतौ सह देवं त्वत्तनयं भगवान् भूतभावनः अभ्यषिञ्चत देमयात्मा मगधानां प्रति प्रभो मोचयामास राजन्यान् संरुद्धमागधेनये जयश्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धोत्तरार्धे जरासन्दवधो नाम द्विसप्ततितमोऽध्यायः श्रीराधा गोविन्दचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। त्रिसप्ततितमोऽध्यायः श्रीशुकवाच अयद्वेषदान्यष्टो लीलया निर्जता ते निर्गता गृद्रोण्यां मलिनामलवासः सच्छामा शुष्कवदना संरोधपरिकर्षता ददृशस्ते घनश्यामं पीतकौसेवाससं श्रीवत्साङ्गं चतुर्बाहुं पद्मगर्भारुणेक्षणं चारुप्रसन्नवदनं स्फुरन्मकरकुण्डलं पद्महस्तं गदाशङ्करधाङ्गै रूपलक्षतं किरीटहारकटककटिसूत्राङ्गदाचितं भ्राजद्वरवणिग्रीवं निवीतं वनमालया पिबन्तवचक्षुर्भ्यां लिहन्तवजीह्वा जिघ्रन्तवनासाभ्यां रम्भन्तव बाहुवे प्रणयमर्हतवाप्मानमर्दो पादयोर्हरे कृष्णसन्दर्शनाल्वाधध्वस्तसंरोधनक्लमः प्रशंसस्वऋषिकेशं गोर्भिप्राञ्जलयो नृपाः राजानुच नमस्ते देवि देवेश प्रपन्नार्तिराभ्यः प्रपन्नान् प्राहिणः कृष्ण निर्वण्णान् घोरसंस्कृते नैनं नाथान्नसूयाममागतं मधुसूदनानुग्रहो यद्भवतो याज्ञां राज्यच्युत विभो राज्येश्वर्य मदोन्नद्दो न श्रेयो विन्दते नृपः त्वन्माया मोहितनित्या मन्यते सम्पदोचलाः मृगतृष्णां यथा बाल मन्यन्ते उदकाश्यम् एवं वैकारिकीं मायामयुक्तावस्थचक्षते वयं पुरा श्रीमदनष्टदृष्ट्यो जिगीषयास्यायतरे ततस्मृता ग्रन्थः प्रजास्वातिनिर्घणा प्रभो मृत्युं पुरस्ता विगणय्य दुर्मदात एव कृष्णाद्य कबीररङ्गसा दुरन्तवीर्येण विचारता श्रिय कालेन तन्वा भवतो अनुकम्प्या विनष्टदर्पाश्रणो स्वरामते अथो न राज्यं मृगतृष्णिरूपितं देहेन सुसत्प्रदतारुजाम्भवा उपासदिभ्यं स्पृहयामहे विभो क्रियाबलं प्रेत्य च करणरोचनं त्वं नः समादशोपायं येन ते चरणोब्जयो स्मृतिर्यथा न विरमेदपि संसृताम्यः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीशुकवाच संस्तूयमान भगवान् राजभिर्मुक्तबन्धने तानाः करुणस्तात् शरण्यश्लक्ष्ण्याग्रः श्रीभगवानुवाच अद्य प्रभृति वोपा मय्यात्मन्यखिलेश्वरे सदृढा जायते भक्तिर्बाढमान् संसदं तथा दृष्ट्या व्यवसतं भूपा भवन्तरितभाषिणः श्रीयेश्वर्यमदोन्नाहं पश्योन्मादकं नृणां हेयो न शोभेनो रावणो नरकोपरे श्रीमदाद्भृषदास्थानां देवदैत्यनरेश्वरा भवन्त एतद्विज्ञाय देहद्युत्पात्यवन्तवत् मां यजन्तो दुरे रक्ता प्रजा धर्मेण रक्षता सन्तवन्त प्रजातन्त सुखं दुःखं भवा भवो प्राप्तं च सेवन्तो मच्चत्तावचरश्यता उदासीना स देहादावात्मरामादृतव्रता मय्या विश्वमनः सम्यक् मामन्ते यस्य ब्रह्मयाशत श्रीशुकवाच इत्यादिश्च नृपान् कृष्णो भगवान् भुवनेश्वर तेषां न्यक्तपुरुषान् श्रियो मज्जनकर्मणि सपर्यां कारयामास सहदेवेन भारत नरदेवोचितैर्वस्त्रे भूषणे स्रग्विलेपने भोजयित्वा वरान्येन स्वस्त्रातान् समलङ्कृतान् भोगेश्च बुधैर्युक्तास्ताम्बूलाद्यैर्नपोचते तैः पूजिता मुकुन्देन राजानं दृष्टकुण्डला विरजुर्मोचिता क्लेशात् ब्रावृडन्ते यथा ग्रहा रथान् सदस्वनारोप्य मणिकाञ्चनभूषदं प्रीणय्य सुन्नतिर्वाक्ये स्वदेशान् प्रत्ययापयत् त एवं मोचिता कृच्छात् कृष्णेन सुमहात्मना ययुस्तमेव ध्यायन्त कृतानि च जगत्पते जगतो प्रगतिर्भ्यस्ते महापुरुषचेष्टतं यथा नृषाद् भगमास्तथा चक्रतन्त्रता जरासन्दं घातयित्वा भीमसेनेन केशव पार्थाभ्यां संयतप्रायात् सहदेवेन पूजिता गत्वा ते खाण्डवप्रस्थं शङ्कादद्मोजतादय हर्षयन्तः स्वशोधो दुरदां चासुकाभः तच्छ्रुत्वा पीतमनसः इन्द्रप्रस्थनिवासिनः मेनिरेमागतं शान्तं राजा चाप्तु मनोरथ अभिवन्द्यात् राजानां भीमार्जुनजनादृताः सर्वमाश्राव्य चक्रात्मना यदनुष्ठितं निशम्य धर्मराजस्तत्केशवेनानुकम्पितम् आनन्दाश्रुकलां मञ्चन् प्रेम्णा नोवाच किञ्चन जय श्रीमद्भागवते महापुराणे पारमहंस्यसंहितां दशमस्कन्धोत्तरार्धे कृष्णाद्यागमने त्रिसप्ततितमोऽध्यायः श्रीराधा गोविन्दचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।
ओम नमो भगवते वासुदेवाय अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरसङ्कल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। अथ चतुस्सप्ततितमोऽध्यायः श्रीशुकवाच एवं युधिष्ठिरो राजा जरासन्धवधं विदो कृष्णस्य चानुभावं तं श्रुत्वा प्रीतस्तमब्रवीत्। युधिष्ठिरोवाच ये शस्त्रैलोक्यगुरवः सर्वे लोकमहेश्वरा वहन्ते दुर्लभं लब्धाशैवानुशासनम्। स भवानरविन्दाक्षो दीनानामीशमानानां धत्तेऽनुशासनं भूमस्तदत्यन्त्यविडम्बनं नैवेकस्याद्वितीयस्य ब्रह्मणः परमात्मनः कर्मभे वर्तते तेजो यशते च यथा रवे न वेते यदभक्तानां ममाहमिति माधव त्वं तवेति न जानाति पशूनामिव व्यकृता। श्रीशुकवाच त्यक्त्वा यज्ञे काले बभ्रे यक्तान् सरत्वजा कृष्णानुमोदितः पार्थ ब्राह्मणां ब्रह्मवादिनः द्वैपायनो भरद्वाज समन्त्रगौतमोषधः वसिष्ठस्य वनकर्णो मैत्रेयकवशस्त्रतः विश्वामित्र वामदेव सुमतिर्जयमनीकतुः कैलः पराशरो गर्गो वैशम्पायन एव अथर्वा कश्यपो रम्यो रामो भार्गवासुरी बीतिहोत्रमदच्छन्दा वीरसेन कृतव्रणः उपहोतास्तथा चान्ये द्रोण भीष्मकृपादयः धृतराष्ट्रः स सदो विदुरश्च महामती ब्राह्मणा क्षत्रिया वैश्या शूद्रा यज्ञतिर्दिक्षवः तत्रैव सर्वराजानो राज्ञां प्रकृतेः नृपततस्ते देवयनं ब्राह्मणा स्वर्णलाङ्गुले दृष्ट्वा तत्र धाम्नायं दीक्षया चक्रेण नृपं हेमाकलोपकरुणावरणस्य यथा पुरा मन्द्रादयो लोकपालविरञ्च भवसंयुता सगणा सिद्धगन्धर्वा वैद्याधरमहोरगा मुनियोर्यक्षरक्षांसि खगकिन्नरचारणाः राजानस्य समाहूता राजपत्न्यस्य सर्वस राजसूयं समय्यो स्म राज्ञः पाण्डुसदस्य वै मेनिरे कृष्णभक्तस्य सुवोपपन्नमपि स्मता अयाजयन् महाराजं याजकादेव वर्चसा राजसूयेन विधवत् प्राचेत समिवामराः स्वत्यन्यवनीपालो याजकान् सदसस्पतीन् अपूजयन् महाभागान् यथावत् समाहितः सदस्याग्र्यार्हणारम्भे विमर्शन्त सभासद नाद्यगच्छन् अनेकान्त्यान् स देव सदा ब्रवीत् अर्हति यच्युतं श्रेष्ठ भगवान् सात्वताम्बति एष वै देवता सर्वा देशकालधनादयः यदात्मकमिदं विश्वं कृतपश्येदात्मकाः अग्निराहुतयो मन्त्रा साङ्ख्यं योगस्य यत्परः एक एवाद्वितीयो सा वै तदात्म्यमिदं जगत् आत्मनात्मा श्रेयसभ्यसृजत्यवत्यन्त्य च विविधानि कर्माणि जनयन् यदपेक्षया ऐहते यदयं सर्वश्रेयो धर्मादिलक्षणं तस्मात् कृष्णाय महते दीयतां परमार्हणम् एवं चेत सर्वभूतानाम् आत्मश्चारणं भवेत् सर्वभूतात्मभूताय कृष्णायानन्यदर्शने धियं शान्ताय पूर्णाय दत्तस्यानन्तमिच्छता इत्युक्त्वा सह देवो भूतूष्णीं कृष्णानुभावे तत्श्रुत्वा तुष्टुः सर्वे साधु साध्विति सत्तमा श्रुत्वा दुर्जरितं राजा ज्ञात्वा यार्दं सभासदं समर्हयत् ऋषिकेशं पीतः प्रणयविभला तत्पादावनज्ञाप्य शिरसा लोकपावनी सभार्य सानुजामात्य सकुटुम्बो वहन्मदा वासोभिपीतकौशैर्भूषणैश्च महादने अरयत्वा पूर्णाक्षो नाशक्नो नाशकत् सबवे समवेक्षितम् इत्थं सभाजतं वीक्ष सर्वे प्राञ्जलयोजना नमोदयेति नेमस्तन् वेदो पश्वपृष्टयः इत्थं निशम्यतमघोषसदस्वपीठादुत्थाय कृष्णगुणवर्णनजातवन्योच्छप्य सा बाहुमिदमाह सदस्यमर्षि संस्राव्यन् भगवते परुषाण्यभीतः ईशोदरत्यः कालेति सत्यवती श्रुति वद्धानापि यद्बुद्धिर्बालवाक्ये विभिद्यते इयं पात्रवदां श्रेष्ठा मां बन्ध्वं बालभाषितं सदसस्पदय सर्वे कृष्णो यस्सम्मतोरणे तवो विद्या प्रतिधरा नानाविद्वस्तकल्मषान् परमर्षन् ब्रह्मनिष्ठान् लोकपालेश्च पूजितान् सदसस्पतीनतिक्रम्य गोपालकुलपांसनः यथा काकप्रोडासं सपर्यां गतमर्हति वर्णाश्रमकुलापेत सर्वधर्मबहिष्कृतः स्वेरवर्ति गुणैर्हीनः सपर्यां गतमर्हति यातिनेषामिकुलं सप्तं सद्भिर्बहिष्कृतं वृथापानर्थं शश्वत्सपर्यां कथमर्हति ब्रह्मर्षिदेवतां देशान् हित्वेति ब्रह्मवर्चसां सभद्रं दुर्गमाश्रित्य बाधन्ते दश्यव प्रजा एवमादिन्य भद्राणि ववासि नष्टमङ्गलः नवाच किञ्चित् भगवान् यथा सिंहसभारुतं भगवन्नन्दनं श्रुत्वा दुष्यं तत्सभासद कर्णो विधाय निर्जिग्म स्रवन्तश्चेदपं वृषा निन्दां भगवतः शृण्वस्तत्परस्य जनस्य वा ततो नापेति यः सोऽपि यात्यतः सकृताच्युतः तदा पाण्डुसदा क्रुद्धः मत्स्यकेकसृञ्ज्यादायुधा समर्थस्तु शिशुपालजघांसवः ततश्चेद्यस्तु सम्भ्रान्तो जगृहे खड्गचर्मणे भर्ष्यन् कृष्णपक्षीयान् राज्ञः सदसि भारतः तावदुत्थाय भगवान् स्वान्वीर्यवार्य स्वयं वृषासुरः क्षरान्तचक्रेण जहारापतदौरवैः रिपोः शब्दः कोलालोप्या शिशुपाले हतो महान्तस्यानुयायिनो भूपादद्रवुर्जीवितेषिणः चेद्य देहोत्यं ज्योतिर्वासुदेवं पापिषत् पश्यतां सर्वभूतानामल्केव भविचाघाच्यता जन्मत्रयानुगुणित वैरसंरभ्यादिहाध्यायस्तन्मयतां यातो भावो हि भवकारणं ऋग्भ्यः सदस्येभ्यो दक्षिणां विपुलामकां सर्वान् सम्पूज्य विविधान् चक्र
चक्रेऽहं रथवेकराट् साधयित्वा कृतं राज्ञः कृष्णयोगेश्वरेश्वरवासगतजन्मासांसद्भिर्व्याचितः ततोऽनुज्ञापराजान मनिच्छन्तुं विश्वरः ययो सभार्य सामात्य सुभरं देवकीसुतः वर्णतं तत्वाख्यानं मया ते बहुवस्त्रं वैकुण्ठमासनोर्जन्म विप्रशापात् पुनः पुनः राजसूयातवर्तेन स्नातो राजा श्रेष्ठः ब्रह्मक्षत्रसभा मध्ये शशुभूसुराडिव राज्ञा सभा जता सर्वे सुरमानवखेचराः कृष्णं कृतं च संसन्त सुधामानियोर्मदा दुर्योधनमृते पापं कलिं गुरुकलामयं यो न सेह स्प्रियं स्फीतां दृष्ट्वा पाण्डुसदस्यतां य इदं कीर्तयेद्विष्णु कर्म चैत्यवदादिकं राजमोक्षं विधानं च सर्वपापै प्रमुच्यते जय जय श्रीमद्भागवते महापुराणे पारमसां संहितायां दशमस्कन्धे उत्तरादे शिशुपालवधो नाम चतुःसप्ततितमोऽध्याय श्री राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। अथ पंचसप्ततितमोऽध्याय राजोवाच अजातशत्रुस्तं दृष्ट्वा राजसूयमहोदयं सर्वे मोदरे ब्रह्मण्यदेवाय समागताः दुर्योधनं वर्जयित्वा राजानः शर्षयसुरा इति श्रुतं न भगवांस्तत्र कारणमुच्यतां ऋषुर्वाच पितामहश्यते यज्ञे राजसूयमहात्मनः बान्धवापरिचर्यायां तस्यासन् प्रेमबन्धनाः भीमो महान् साध्यक्षो धनाध्यक्ष सुयोधनः सह देवस्तु पूजायां नकुलो द्रव्यसाधने गुरुशुश्रूषणे जिष्णु कृष्णः पादावने जने परिवेशने भद्रजाकर्णोदाने महामना युधानो विकर्णश्च हार्दिक्योदरादयः बाह्निकपत्रा भूर्याद्य ये च सन्तर्दनादयः निरूपिता महायज्ञे नानाकर्मसु ते तदा प्रवर्तन्ते स्म राजेन्द्रराज्ञः प्रचिकीर्षभा ऋत्विक्स्वदश्च भवत्स सुयत्तमेष सृष्टेश समर्हणदक्षिणावे चेद्ये च सात्वतपते शरणं प्रविष्टे चक्रस्ततस्तवव्रतस्नपनं जनद्यां मृदङ्गशङ्खपणवधन्धर्यानकगोमुखा बाधित्राणि विचित्राणि नेदुराव प्रभोत्तते नर्तक्यो ननतुरष्टगायका यूतशोजगो वीणा वेणुतलोन्नादस्तेषां स दिवसस्पृशम् चित्रध्वजपदाकाग्रैरभिवेन्द्रश्चन्दनार्वभिः स्वलङ्कृते वटेर्भुवा निटयोरक्ममालिना यदसृञ्जकाम्बोज कुरुकैककोसला कम्पयन्त पदा भवं सैन्यैर्यजमानः पुरःसरा सतश्चत्वतिजश्रेष्ठा ब्रह्मघोषेण भूयसा देवर्षि पितृगन्धर्वास्तष्टुभूपस्वर्षिणः स्वलङ्कृता नरा नार्यो गन्धास्त्रभूषणाम्बरै विलिम्पन्त्यो विषञ्चन्त्यो विजयुर्विविधैरशेते लगोरसगन्धोद हरिद्रासान्द्रकुङ्कुमे कुम्भर्लिप्ता प्रलिम्पन्त्य विजयुर्वारयोषतः गुप्तान्नभिर्निरगमन्नुपलब्धमेतद्देव्यो यथा दिव्यविमानपरेन्द्रेभ्यः तमातुलेय सखिभिः परिषच्यमानः सव्रीडाः सुभिखसद्वदनाभिरेजुता देवदानतसखिभिः शशेर्च धृतिभिः कृन्नाम्बरा विपदगात्रकचोरमध्य औत्सुक्यमुक्तकबरा चपमानमाल्याक्षोभं दधुर्मलधियां रुचिरैर्विहारै ससम्राटतमारूढः सदस्वं रुक्मालिनं विरोचत स्वपत्नीभिः क्रियाभिः कृतराडिव पत्नी संज्ञा जप प्रत्यय शरत्वादैतमत्रजः आचान्तं स्नापया चक्रुर्गंगायां स कृष्णया नेवदन्दुभयो नेदुर्नरदन्दुविभीषमं ममुचोपस्वर्षाणि देवर्षि पितृमानवाः श्वश्नस्तत्र तदा सर्वे वर्णाश्रम्यता नरा महापातक्यपियतः सद्यो मच्येत किल्बिषात् अथ राजा तीक्ष्णमयि परिधाय सुलङ्कृता ऋत्विक्स्वदश्च विप्रादीन् अनार्चाभरणाम्बरे बन्धोज्ञाति नृपान्मत्र श्रीदुन्यास सर्वस अवीक्ष्णं पूजयामास नारायणपरो नृपः सर्वे जनाः सूर्यरुचो मणिकुण्डलस्त्र कृष्णे उष्णीशकञ्चुकतुकूलमहार्घ्यहारा नार्यश्च कुण्डलयोगालकवृन्दजुष्ट भक्तश्रियकनकमेखलया विरेजो अथर्तिजो महाशीला सदस्या ब्रह्मवादिनः अब्रह्मक्षत्रियविट्शूद्रा राजानो ये समागताः देवर्षि पितृभूतानि लोकपाला सानुगा पूजितास्तमनुज्ञाप्य स्वधामानि यो नृप हरिदासस्य राजर्षि राजसूयमहोदयं नेवाद्रव्यं प्रशंसन्त पिबन् प्रत्योर्मतं यथा ततो युधिष्ठिरो राजा स्वेत्सम्बन्धिबान्धवान् प्रेम्णा निवासयामास कृष्णं च त्यागकातरः भगवानपि तत्राङ्गन्यवासी त्वत्प्रियङ्गरः प्रस्थापयद्वीरांश्च साम्बादीश्च कुशस्थलीं इत्थं राजा धर्मसुतो मनोरथमहार्णवा सदुस्तरं समुत्तीर्य कृष्णिनासीद्गतज्वरः एकदान्तपुरे तस्य वीक्षादूर्यधनश्रितम् अतप्य राजसूयश्च महित्वं चाच्युताननः यस्मिन् नरेन्द्रदितिजेन्द्र सुरेन्द्रलक्ष्मी नानाविभान्तिकलविश्वजोपकृप्ता ताभिपतेन्द्रपदराजसुतोपवस्ते यस्यां विषक्तहृदयं कुरुराडतप्यत् यस्मिन् सदा मधुपतेर्महिषिसहस्रं श्रोणीभरेण सनके कनक
कुणतङ्गृशोभं मध्ये सुजारकुचकुङ्कुमशोणहारं श्रीमन्मुखं प्रचलकुण्डलकुन्तलाढ्यं सभायां मया क्लृप्तायां क्वापि धर्मसुतोद्राट् मृतोनुजैर्बन्धुभिश्च कृष्णेनापि स्वचक्षुषा आसीना काञ्चने साक्षात् आसने भगवानिव पारमेष्ट्या सदा श्रियाजश्च स्तूयमानश्च बन्दिभिः तत्र दुर्योधनोमानि परितो भ्रातृभिन्नव किरीटमाली न्यविशत्स्यहस्तक्षपन्नृषा स्थलेभ्य गृह्णात् वस्त्रान्तं जलं मत्वा स्थलेपतः चले च स्थलवद्भृद्भ्रान्त्या मयमायापि मोहितः जयः स भीमस्तुं दृष्टा स्त्रियो नृपतयोपरे निर्वायमाणाप्यङ्गराज्ञा कृष्णानुमोदितः स व्रीडितो वाग्वदनो रुषाज्वलन् निष्क्रम्य तुष्णीं प्रयोगजसायं हायेति शब्दसमानभूत्सदा मजातशत्रुविमना एवाभवत् बभूव तुष्णीं भगवान् भुवो वरं समुज्जैर्षर्वमति स्म यदृशा एतत्ते वेदं राजन् यत्पृष्टो यत्त्वया सुयोधनश्च दौरात्मं राजसूय महाकृतो द्विजश्रीमद्भागवते महापुराणे पारमहंस्यां समस्कन्धोत्तरार्धे दुर्योधनमानभङ्गो नाम पञ्चसप्ततितमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। अथ षट्सप्ततितमोऽध्यायः। श्रीशुकवाच अथान्यदपि कृष्णश्च शृणु कर्माद्वदन्नभ क्रीडा नरशरीरस्य यथा सौभपतिरितः शिशुपालसखः साल्वो रुक्मिणीद्वः आगतः यदुभिर्नजितः सख्ये सङ्ख्ये जरासन्धादयः सदा साल्वः प्रतिज्ञामकरोत् शृण्वतां सर्वभुभुजाम् आयादविंश्वां करिष्ये पौरुषं मम पश्यत इति मूढः प्रतिज्ञाय देवं पशुपतिं प्रभुम् आराधयामास नृपपासं वृष्टिं सकृद्गसन् संवत्सरान्ते भगवान् आशुतोषमापति वरेण छन्दयामास साल्वं शरणमागतं देवासुरमर्ष्याणां गन्धर्वो रगरक्षसाम् अवेद्यं कामकं बभ्रे शयानं वृष्णिभीषणां तथेति गिरिशादिष्टो मयः परपरिञ्जयः पुरं निर्माय साल्वाय परादात्स्वभयमस्मदम् सर्वद्वा कामकं यानं तमोद्याम शुद्रासदं ययोद्वारवतीं साल्वो वैरं वृष्णीकृतं स्वरं निरुध्य सेनसा साल्वो महत्या भरतर्षभ पुरीं बभञ्जो भवनान्यद्यानानि च सर्वसः सगोपुराणि द्वाराणि पासादाट्टालतोलिकाः विहारांस विमानाग्र्यनिपेतु शस्त्रविष्टयः शूलाद्रमाशासनयः सर्प आशारशर्कराः प्रचण्डश्चक्रवातवो रजसाच्छादितः दिश इत्यर्गमानः सौभेन कृष्णस्य नगरी वृषं नाभ्यापद्य स्वराजस्त्रिपुरेण यथामहि प्रद्युन्म भगवान् वीक्ष बाध्यमानान् जा प्रजा मावेष्ट्यत्यभ्यता वीरोरथारूढो महायशा सातके शारदेष्णश्च साम्बक्रूरसहानुजार्दक्यो भानुविन्दश्च गदश्च सुखधारणो अपरे च महेश्वास रथयूतपयूतपानिरय्योर्दंशता गुप्ता रथे भाषपदातिभिः ततः प्रवृते युद्धं शाल्वानां यदुभिः सह यथासुराणां विवदेस्तु मूलं रोमर्षणं ताश्च सौपतिर्माया दिव्यास्त्रे रुक्मिणीसुतः क्षणेन नाशयामास नैशं तमवोष्णगः व्यव्यातपञ्चविंशत्या स्वर्णपुङ्गैरयोर्मुखे साल्वश्वधजनीपालं शरे सन्ततपर्विशतेनाताडयत् साल्वम् एकेकेन सैनिकान् ददभिर्दर्शभिर्नेतान् भिर्नेत्रिन् वाहनानि तविस्त्रिभिः तमद्भुतं महत्कर्म प्रद्युम्नस्य महात्मनः दृष्ट्वा तं पूजयामासु सर्वे सुप्रसैनिका बहुरूपैकरूपं तद्दृश्यते न च दृश्यते मायामयं मयकृतं दुर्विभाव्यं परेरभूत् क्वचित् भूमौ क्वचित् व्योम्नि गिरिमूर्ध्नि जले क्वचित् चक्रवद्भ्राम्य सौभं तदद्रवस्ततं यत्र यत्रोपलक्ष्येत सशोभ सैनिकः साल्वस्तत्तत्सतो मञ्चन् सरान् सात्वतयूथपा शरीरग्निर्कसंस्पर्शेराशी विशदरासदेः पीड्यमानपराणिकशाल्वमुह्यतपरैरपेः साल्वानीकपशस्त्रोगिर्विष्णुभीरावशार्दिता न तत्यचूरणं स्वं स्वं लोकद्वयोजिगीषवः साल्वामात्यतमान् राम प्रद्युम्नं प्राक्प्रपीडितः आसाद्यगतया मौर्व्याव्याहत्य बननद्बली प्रद्युन्म गदया शीर्णभक्षस्थलमरिन्दमम् आपोवाहरणासूतो धर्मविद्दारुकात्मज लब्धसंयमुहूर्तेन काष्णे सारथिमब्रवीत् अहो असाधुदं सूत यदरनाम्नेपसर्पणं न यदूनां कुले जातः श्रूयते रणविच्युत विना मतक्लीवचत्तेन सूतेन प्राप्तकल्पिषात् किं न वक्ष्यामि संगम्य पतरो रामकेशवो अयोध्या सम्यगपक्रान्त पृष्ठस्तत्रात्मनक्षमं व्यक्तं मे कथयिष्यन्ति यशन्त्यो भ्रातृजामयः क्लैब्यं कथं करमीर तथान्ये कथतामृते श्रीसारथिर्वाच धर्मं जानता युष्मन् कृतमेतन्मया विभो सूतकर्चकतं रथे रक्षेद रथिनं सारथिं रथे एतद्वदत्वात् भवान् मया पवाहितोरणात् उपसृष्ट परिणेति मूर्छतो गदयातः जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धोत्तरार्धे शाल्वयुद्धे षट्सप्ततितमोऽध्यायः। श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।
अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरः सङ्कल्पास्तस्य सध्यन्ति स याति परमां गतिम् अथ सप्तसप्ततितमोऽध्यायः श्रीशुकवाच सतूपस्पृश्य शैलदंसुतो धृतकार्मुका नयामां निमदपार्श्वं वीरस्त्वित्वा सारथिं बधवन्तं स्वसैन्यानि दिवन्तं रुक्मणी सतः प्रत्यहत्य प्रत्यविद्य नाराचैरष्टविस्मयं चतुर्भिश्चतुरो वाहान् सूतमेकेन चाहनत् द्वाभ्यां धनुश्च केतुं च शरेणान्येन वेशरः गदासात्विकसाम्राज्या जग्नो सौभवतिर्बलम् केतु समुद्रसौभया सर्वे सञ्चन्नगन्धरा एवं यदूनां साल्वानां निघ्नतामितरेत्रं युद्धं तृणपरात्रं तदभूत्तमूलमुल्बणम् इन्द्रप्रस्थं गतः कृष्ण आहूतधर्मसूनुना राजसूयतदभृतेषु बाले संस्थिते कुरु वृद्धाननुज्ञाप्य मुनिश्च ससतां वृथां निमित्यान्यतिघोरेण पश्यन् द्वारवतीं ययो आह चाहमिहायात आर्यमिश्राविसङ्गतः राजन्यास्यद्भक्षीय नूनं हन्योपरिं मम वीक्ष्य तद्गतनं स्वानां निरूप्य पुररक्षणं सौभं च साल्वराजं च दारुकं प्रह केशवः कथं प्रापयामेषु तः साल्वस्यन्तिकमासुवे संभ्रमस्तेन कर्तव्यो मायावी सौभराडयमित्युक्त्य शोधयामास रथमास्तादारुकः वसन्तं ददृशो सर्वेश्वे परे चारुणानजं साल्वस्य कृपा कृष्णमालोक्य हतप्रायबलेश्वरः प्राहरत् कृष्णसूताय शक्तिं भीमरवामृधे तामापतन्तीं नवसीं महोल्कां विभङ्गसा भाषयन्तं दिशः शौरी सायकेषु तथाच्युनत् तं च षोडशभिर्विद्या बाणे शोभं चखे भ्रमात् अवध्य शरसन्दोहे कं सूर्यरश्मिभिः साल्वः शौर्यस्तुतो सभ्यं शारङ्गधन्वना बिभेतन्यपतद्स्मात् शारङ्गमासीत् तदद्भुतं हाहाकारो महानासीत् भूतानां तत्र पश्यतां विनद्य स्वराडच्चेरदमाह जनार्दनं यत्त्वया मूढनः शक्यर्भ्रातुर्भायाते क्षदां प्रमतः ससभा मध्ये त्वया व्यापादितः सखा तं त्वाद्यनुषतिर्बाणैरपराजितमानिनां नयाम्य पुनरावृत्तिं यदि तिष्ठेन्ममाकृतः श्रीभगवानुवाच वृथा त्वं कथ्यसे मन्दं न पश्यन्त्यकेन्द्रकं पौरुषं दर्शयन्ति स्म शूरा न बहुभाषण इत्युक्त्वा भगवान् श्लब्धं भगवात् शालभं गदया भीमवेगया तताडजत्रो संरब्धः स चकम्पे वमन्नश्रीक् गदायां सन्निवृत्तायां शालभस्तन्त्रधीयत ततो मुहूर्तागत्य पुरुषस्रसाचितं देवज्ञा प्रहितोऽस्मीति नत्वा प्राहवचोरदन् कृष्ण कृष्ण महाबाहो पिता ते पितृवत्सल बद्ध्वापनीतसाल्वेन सौनिकेन यथा पशो निशम्य प्रियं कृष्णमानुषीं प्रकृतिं गतः विमानस्को गृहीष्णेहात् भवासे प्राकृतो यथा कथं राम सम्भ्रान्तं जत्वा जयं सुरासुरे साल्वेनाल्पीयसानीता पिता मे बलवान् विधि इति ब्रुवाणि गोविन्दे सौभराट् प्रत्युपत्सतः वसुदेवं वाणीय कृष्णं चेदं वाचस एष ते जनता तातो यदर्थं जीवसे वधस्वे वीक्षतस्त्वेम उमेशश्चेदपाहि बालस एवं निर्वश्य मायावी खड्गेनानकदुन्दुभे उत्कृत्य श्रादाय हस्तं सौभं समाविशत् ततो मुहूर्तं प्रकृतावप्लुतः स्वबोध आस्ते स्वजनानुसङ्गता महानुभावस्तदवद्यासुरे मायां शालवप्रसदामयोदितां न तत्र दूतं दपितुः कलेवरं प्रबुद्ध आजो समपश्यदच्युत स्वाप्नं यथा चाम्रचारणां नृपं स्ववस्थमालोक्य निहन्तमद्यत एवं वदन्ति राजर्षिरषयः केचयान्नुता यत्स्ववाचो विरुध्येत नूनं तेन स्मरन्त्युत कस्वोकमोह स्नेहो वा भयं वा यज्ञसम्भवा कचाखण्डत विज्ञान ज्ञानेश्वर्यस्तखण्डत यत्पादसे वर्जति आत्मविद्या हिन्वन्तनाद्यात्मविपर्यगृहं लभन्त आत्मीयमनन्तमेश्वरं कतो न मोह परमश्व सद्गते तं शस्त्रभूगे प्रहन्तमोजसा साल्वं सरेशौर्यममोघविक्रमः विद्वाचनद्वर्मधनुशिरोमणि स्वभं च शत्रुर्गदयारुरोजः तत्कृष्णः स्थिरतयाविचूर्णितं पपाततो ये गदया सहस्रता विसृज्य तद्भूतलमास्ततो गदा मद्यं शालवोच्युतमद्भ्यगाद्गतम् आधावतः स्वगतं तुश्च बाहं भल्लेन चत्वादर्धाङ्गमद्भुतं वधाय सालवश्वल्यार्कसन्ध्यं बिभ्रद्वकौसार्क इवोदयाचलाय हारतेनेव शरसकुण्डलं किरीटयुक्तं पुरमायनो हरिः वज्रेण प्रत्यस्य यथा पुरन्दरो बहुबाहायति वचस्तदाण्डां तस्मिन्नपतते पापे सौभे च गदयाते नेतृतन्दुभयोराजन् दिविदेवि गणैरता सखीनामपचितिं कुर्वन् दन्तावक्तरोषाभ्यगात् श्रीमद्भागवते महापुराणे पारमसंहितायां दशमस्कन्धत्रादे सौवधो नाम सप्तसप्ततितमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरः सङ्कल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम् ओं नमो भगवते वासुदेवाय अथ अष्टसप्ततितमोऽध्यायः श्रीशुकवाच शिशुबालस्य सालवस्य पौण्ड्रकस्यापि दुर्मति परलोकतानां च कुर्वन् पारोक्षसौहृदम् एकवदाति संरद्धो गदापाणि प्रकम्पयन् पद्भ्यामिमां महाराज महासत्त्वोपदिश्यत तं तथा यान्तमालोक्य गदामादाय सत्वरः अवप्लत्यर्थात् कृष्णः सिन्धुं वेलेव प्रत्यधात् गदा मध्यम्यकारशो मुकन्दं प्रादुर्मद दृष्ट्या दृष्ट्या भवानद्य मम दृष्टिपथं गता त्वं मातुलेन कृष्ण मित्रतं मा जगांससि यतस्त्वां गदया मन्दनिश्ये वज्रकल्पया तर्ह्यारण्यमवेप्यज्ञ मित्राणां मित्रवत्सल
बन्धुरूपमरिमहत्वा व्याधिं देहचरं यथा एवं वृक्षस्तदन्वाक्ये कृष्णं तोत्रैर्वैद्वं गदया ताडयन्मूर्तिं सिंहवद्विनदच्च सः गदयावेतोऽप्याजौ न च चालयतुद्ध्वा कृष्णोऽपि तवान् गुर्व्या कौमोदक्यासनान्तरे गदा निर्विन्नहृदयोद्ममण्डुधरं मुखात् प्रसारे केशवायं ग्रीन्ध्रण्यां नवतद्वसो तथा रुजुः सूक्ष्मतरं ज्योति कृष्णमाविशदद्भुतं पश्यतां सर्वभूतानां यथा चैद्यवधे नृप विदुरथस्तु तद्भ्राता भ्रातशोकपरिवृत आगच्छद स चर्मभ्या मुच्चस्तज जघान् स्यात् तस्य चापतः कृष्णश्चक्रेण क्षरणेमिना शिरोजहार राजेन्द्र सकीटं सकुण्डलम् एवं सौभं च सालवं च दन्तवक्त्रं सानुजं हत्वा दुर्विषहारण्ये श्रमानवे मुनिभिः सद्यगन्धर्वे विद्याधरमहोरगे अप्सरोभे पितृगणैर्यक्षैकन्नरचारणे उपगीयमान विजय कुसुमैरविवर्षत वृतश्च विष्णुपरे विवेशालङ्कृतां पुरीम् एवं योगेश्वरः कृष्ण भगवान् जगदीश्वर ईयते वशदृष्टीनां निर्जितो जयतीति सः श्रुत्वा युद्धोद्धमं रामः करुणां सह पाण्डवे तीर्थाभिषेकव्याजेन मन्द मध्यस्थ प्रयतो प्रेयो किल स्नात्वा प्रवासन्तर्भ्य देवर्षि पितृमानवान् सरस्वतीं प्रतिष्णोतुं ययो ब्राह्मणसमृता पृथूदकं बिन्दुसरस्त्रयतकूपं सदर्शनं विशालं ब्रह्मतीर्थं च चक्रं प्राचीं सरस्वतीं यामुनामनुयान्येव गङ्गामनुच भारत जगामनयेमिषं यत्र ऋषिः सत्रमासते तमागतमभिप्रेत्य मुनियो दीर्घशत्रुणा अभिनन्द्य प्रधान्यायां प्रणम्योऽध्यायचार्चयन् सोर्चितः सपरिवारः कृतासनपरिग्रह रोमहर्षणमासीनं महर्षिशिष्यमेक्षद अप्रत्युत्थायनं सूतमकृतप्रणुराञ्जनेः मध्यासीनं च तान् विप्राश्चको बोद्वीक्षमाधवः कस्मात् सायमान् विप्रान् अध्यास्ते प्रतिलोमज धर्मपालान् सदैवास्मान् बदमरति द्रुमति ऋषिर्भगवतो भूत्वा शिष्योदित्य बहूनि च सेतिहासपुराणानि धर्मशास्त्राणि सर्वश अदान्तस्याभिनीतस्य वृथा पण्डितमानिनः न गुणाय भवन्ति स्म नटस्येवाजितात्मनः एतदर्थो हि लोकेऽस्मिन् अवतारो मया कृतः बध्या मे धर्मध्वजनस्ते हि पादकिनोदिकः एतावदुक्त्वा भगवान् वृतो सद्वदावपि भावित्वा त्वं कुशाग्रेण करस्थेन हनत्प्रभुः हेति वादनः सर्वे मुनयः खिन्नमानसाः ऊचु सङ्घर्षणः मधर्मस्ते कृतः प्रभो अस्य ब्रह्मासनं दत्त्वम् अस्माभिर्यतु नन्दन आयुश्चात् क्लमं तावद् यावत् सत्रं समाप्यते अजानते वा चरितस्त्वया ब्रह्मपदो यथा योगेश्वरस्य भवतो नाम्ना योऽपि नियामकः यद्येतद् ब्रह्मत्याया पावनं लोकपावन चरिष्यते भवान् लोकसंग्रहो नित्यचोदितः श्रीभगवानुवाच करिष्येवत निर्वेशं लोकानुग्रहकाम्या नियमः प्रथमे कल्पयावान् सदुविधीयतां दीर्घमायुर्वते तस्य सत्त्वमिन्द्रियमेव च आशा सदं यत्तद् ब्रह्म ब्रूत साधये योगमाया शीर्षः च अस्त्रस्य तव वीर्यस्य मृत्योरस्माकमेव च यथा भवेद्वच सत्यं तथा राम विधीयतां श्रीभगवानुवाच आत्मा वै पुत्रोत्पन्न इति वेदानुशासनं तस्मादस्य भवेद्वक्ता आयुरिन्द्रियसत्त्वान् किं वः कामो मुनिश्रेष्ठा ब्रूताहं कर्वाण्यतः अजानतस्त्वपचितं यथा मे चिन्तयामदा श्रीश्रीशयोचुः इलवल्वस्य सदघोरो बल्वलो नाम दानवः सदूषयति न सत्यमेत्य पर्वणि तं पापं चेदाशारः तन्न शुश्रूषणं पुटं पूयशोणितबिण्मोद्रश्रामांसाभिवर्षणं ततश्च भारतं वर्षं परित्य सुसमाहिता चरित्वा द्वादशामासास्तीर्थस्न्यायी विशुद्ध्यसे जय श्रीमद्भागवते महापुराणे पारमहंस संहितायां दशमस्कन्धोत्तरार्धे बलदेवचरिते बल्वलवधो प्रक्रमो नाम अष्टसप्ततितमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम् ओं नमो भगवते वासुदेवाय एकोनशीतितमोऽध्यायः श्रीशुकवाच ततः पर्वण्यपावृत्य प्रचण्डपांसुवर्षण भीमो वायुर्भोजराजन् पूयगन्धस्थ सर्वसा ततो मेद्यमयं वर्षं बल्वलेन विनर्वत आभवद्यज्ञशालायां योऽन्यदृश्यत शूलधृक् तं विलोक्य बृहत्कायं भिन्याञ्जनपयोपमं तप्तताम्रशकास्मस्रं दृष्टोग्रभृकुटीमुखं सस्मारमसलं रामपदशैन्यविदारणं फलं च दैत्यदमनं ते चूर्णमुपतस्सरोतमाकृष्यलाग्रीण बल्बलं गगनेचरं मुसलेनाहनत्क्रुद्धो मूर्ध्नि ब्रह्मद्रहं बलसोपतद्भुवि निर्भिन्नललाटो श्रीसमुत्सृजन् मुञ्जन्नार्तसुरं शैलो यथा वज्रातोरुणः संस्तूयमुनयो रामं प्रयुज्यावतथा शशाभ्यसञ्जन्महाभागवृद्धघ्नं विबुधायता वैजयन्तीं सुधर्मालां श्रीधामाम्लानपङ्कजां रामाय वाससे दिव्यान्याभरणानि च तैरभ्यनुज्ञात कौशिकीमेत्य ब्राह्मणे स्नात्वा सरोवरमगाद् यतः स रयोरास्त्रपाद अनुस्रोतेन सरसं प्रयागमुपगम्य सः स्नात्वा सन्तर्पदेवादीन् जगामबलाश्रमं गोमतीं गण्डकीं स्नात्वा विपशां शोणाप्लुतः गयां गत्वा पदत्रिनष्टा गङ्गासागरसङ्गमे उपस्पृत्य महेन्द्राद्रौ रामं दृष्ट्वा अभिवाद्य च सप्तगोदावरीं वेणां पम्पां भीमरथिं गतः स्कन्दं दृष्ट्वा यो राम श्रीशैलं गिरिशालयं द्रविडेषु महापुण्यं दृष्ट्वा वेङ्कटं प्रभो कामकोष्णीं पुरीं काञ्चीं कावेरीं च सरिद्वरीं श्रीरङ्गाख्यं महापुण्यं यत्र सन्निहितवरे सभाद्रिं हरे क्षेत्रं दक्षिणामथुरां तथा सामुद्रं सेतुमगमन् महापातकनाशनं तत्रायुतमदाधेनुर्ब्राह्मणे
पिबलायुधः कृतमालां ताम्रपर्णिमलयं च कुलाजलं तत्रागस्तं समासीनं नर नमस्कृत्याभिवाद्य च योजितस्त्वेन चाशीभिरनुज्ञातो गतोर्णकं दक्षिणां तत्र कन्याख्यां दुर्गां देवीं ददर्श स तथा फाल्गुनमासाद्य पञ्चाप्सरमसत्मसमत्तमं विष्णुसन्निहितो यत्र स्नात्वा स्पर्शदगवायतं ततो विव्रज्य भगवान् केरलास्तोत्रकर्तकान् गोकर्णाख्यं सुभक्षेत्रं सान्निध्यं यत्र धूर्जटे आर्यां द्वैपायनीं दृष्ट्वा शूर्पारकमगाद्बलः तावीं पयुष्णीं निर्विन्द्यापपश्चातदण्डकं प्रविश्य रेवामकवद् यत्र माहिस्मतिपुरी मनोतीर्थं वस्पृश्य प्रवासं पुनरागमत् श्रुत्वा तये कथ्यमानं कुरुपाण्डवसंयुगे सर्वराजन्यनिधनं भारं मेनेयतं बव स भीमदुर्योधनयोर्गदाभ्यां युद्धितो मृते भारेश्वरसनं जगाम यदनन्दना यदश्रस्ततं दृष्ट्वा यमो कृष्णार्जुनावपि अभिवाद्य भवस्तुष्णीं किं विवक्षोरिहागतः कदा पाणिभो दृष्ट्वा संरब्धो विजयेषणमण्डलानि विचित्राणि चरन्ताविदमब्रवीत् जवां तुल्यवरो वीरो हे राजन् हे वृकोदर एवम् एकं प्राणादिकं मन्योदेकं शिक्ष्यादिकं तस्मादेकदृश्य युवयो समवीरयो न लक्ष्यते जयन्यो वा विरमत्वफलोरणः न तद्वाक्यं जगृहोत्तरबद्धभैरो नपार्थवत् अनुस्मरन्त्यावन्योन्यं दुरक्तं दुष्कृतानि च दृष्टं तदनुवन्वानो रामो द्वारवतिं ययोग्रसेनादिभिः प्रीतिर्ज्ञातिभिः समभागतः तं पुनर्नैव सम्प्राप्तं ऋषयो याजयन्मदा कृतं गं क्रतुभिः सर्वे निवृत्ता किल विग्रहं तेभ्यो विशुद्धविज्ञानं भगवान् वितरद्विभो येनैवात्मन्यतो विश्वमात्मानं विश्वगम्यतो स्वपत्न्या विवृतस्नातो ज्ञाति बन्धुश्रेद्वृतारेजे स्वज्योस्त्वेवेन्द्रसुवासा षष्ठबलङ्कृता एतद्विधान्यसङ्ख्यानि बलस्य बलशालिनः अनन्तस्य प्रमेयस्य मायामर्त्यस्य सन्तिः यो न स्मरेत् रामस्य कर्माण्यद्भुतकर्मणः सायं प्रातरन्तस्य विष्णोः सहितो भवेत् श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धत्रार्धे बलदेवतीर्थयात्रानुरूपणं नाम एकोनशीतितमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नर संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ॐ नमो भगवते वासुदेवाय। अथ शीतितमोऽध्याय राजोवाच भगवन् यानि चान्यानि मुकुन्दस्य महात्मनः वीर्यानन्तवीर्यस्य श्रोतुमिच्छामहे प्रभो को न श्रुत्वा सकृद्ब्रह्मन् उत्तमश्लोकसत्कथाभिरमेत विशेषज्ञो विषण्णकाममार्गणे सभागयातस्य गुणान् गणीते करोच तत्कर्म करो मनश्च स्मरेद्वसन्तं सृजङ्गमेष शृणोत तत्पुण्यकथा सकर्ण शिरस्वतस्यो भयलङ्घनमानमे तदेव यत्पश्यति तद्विचक्षु अङ्गानि विष्णुरथ तज्जनानां पादोदकं यानि भजन्ति विनित्यं। श्रीशुकवाच विष्णुरातेन सम्पृष्टो भगवान् बादरायणी वासुदेवे भगवती निमग्नहृदयो ब्रवीत्। श्रीशुकवाच कृष्णस्यासीत् सखा कश्चित् ब्राह्मणो ब्रह्मवेत्तमः विरक्त इन्द्रियार्थेषु प्रशान्तात्मा जितेन्द्रियः यदृच्छयोपपन्नेन वर्तमानो गृहाश्रमे तस्य भार्या कुचेलस्य चच्छामा च तथा विदा पतिव्रतापतिं प्राहं लायतापतिनेन सा दरिद्रा सीदमाना सा वेपमानाभिगम्य च ननु ब्रह्मन् भगवतः सखा साक्षात् श्रियापति ब्रह्मण्यश्च शरण्यश्च भगवान् सात्वतर्षभ तमुपेहि महाभागः साधूनां च परायणं दास्यते द्रवणं भूरि सीदते ते कुटुम्बिने आस्ते धनाद्वारवत्यां भोजवृष्णन्दकेश्वर स्मरतः पादकमलम् आत्मानमपि यच्छति किं नर्तकामान् भजतो नात्यभीष्टान् जगद्गुरु य एवं भार्या विप्रो बहुशः प्रार्थितो मृदु अयं हि परमो लाभ उत्तमश्लोकदर्शनम् इति सञ्चिन्त्य मनसा गमनाय मतिं दधे आप्यस्तुपायनं किञ्चित् गृहे कल्याणि दीयतां याचत् चतुरो मुष्टिन् विप्रान् पृथुकतण्डुलान् चैलखण्डेन दानवद्वा भरते प्रादादुपायनं सातानादाय विप्राज्ञ प्रयो द्वारकां किल कृष्णसन्दर्शनं मह्यं कथं स्यादिति चिन्तयन् त्रीणि कुलमान्यनियतीयाय तिस्रकक्षा सद्विजा विप्रो गम्यान्नकवृष्णीनां गृहेष्वच्युतधर्मिणां गृहं अष्टसहस्राणां महिषीणां हरिर्द्विजः विवेशैकतमं श्रीमद्ब्रह्मानन्दं गतो यदा तं विलोक्याच्युतो दूरात् प्रिया पर्यङ्कमासदः सहसोत्थाय चाभ्यत्य दौर्भ्यां पर्यगृहीन्मदा सख्यो प्रियश्च विप्रषैरङ्गसङ्गातिनिवृता प्रीतो व्यमञ्चतबिन्दुनेत्राभ्यां पुष्करेक्षणः अथो भविष्य पर्यङ्के स्वयं सख्यो समर्हणम् ओपहत्यावनिज्याश्च पादौ पादवने जनैः अग्रहेत् शिरसा राजन् भगवान् लोकपावना विलम्बद्दिव्यगन्धेन चन्दनाकुरुकुङ्कुमै धूपैश्रुवेभिर्मित्रं प्रदीपावलिभिर्मुदा अर्चित्वा वेदिताम्बूलं गां च स्वागतमब्रवीत् कुचैलं मलिनं क्षामं द्विजं धवमनिशंसतं देवी पर्यचर साक्षात् चामरभ्यजनेन वे अन्तःपुरजनो दृष्ट्वा कृष्णेनामलकीर्तना विस्मितो भूदतिप्रीत्या अवधूतं सभाजतं किमणेन कृतं पुण्याम् अवधूतेन वीक्षणा श्रियाहीनेन लोकेऽस्मिन् गर्हितेनाधमेन च योऽसौ त्रिलोकगुणा श्रीनिवासेन संवृता पर्यंस्ता श्रियं हित्वा परिशक्तो ग्रजो यथा कथया चक्रतुर्गाथा
भवतां पूर्वा गुरुकुले सतो आत्मनो ललिता राजन् करो गृह्य परस्परं श्रीभगवान् वाच अपि ब्रह्मन् गुरुकुलात् भवता लब्धदक्षिणात् समावृत्तेन धर्मज्ञ भार्योडा सदृशेन वा प्रायो गृहेषु ते चित्तमकामविहतं तथा नैवादिप्रियस्य विद्वन्धनेषु विधं हिमे केचित् कुर्वन्ति कर्माणि कामैरहत चेतसा त्यजन्तः प्रकृतिर्देवैर्यथाहं लोकसङ्ग्रहम् क्वचिदेद गुरुकुले वासं ब्रह्मन् स्मरसिनो यतः द्विजो विज्ञाविज्ञेयं तमसः पारमश्नुते सभे सत्कर्मणां साक्षात् द्विजातेर्यसम्भव आद्योङ्गे यत्राश्रमणां यथाहं ज्ञानदो गुरुः नन्वर्थको विदा ब्रह्मन् वर्णाश्रमताम्यह ये मया गुरुणा वाचा तरन्तञ्जो भवार्णवम् नाहमिज्या प्रजातभ्यां तपसोपशमेन वा तुष्यं सर्वभूतात्मा गुरुशुश्रूषया यथापि न स्मर्यते ब्रह्मन् वृत्तं निवसतां गुरुदारेश्वरितानाम् इन्धनानयने क्वचित् प्रविष्टानाम् आहारण्यं विवर्तो समद्विजः वातवर्षमभूत्ते ब्रह्म निष्ठुरास्तनयत्नवः सूर्यश्चास्तं गतस्तावत् तमसा चावृता दिशः निम्नं कुलं जलमयं न प्राज्ञाति किञ्चन वयं वृषं तत्र महानिलामवे निहन्नमानां वरं संप्लवे दिशो विदन्तोऽथ परस्परं वने गृहीतस्ता परिभ्रमातुरा एतत् विदित्वादिते रवो सान्दीपनर्गुरो अन्वेषमाणो न शिष्यान् आचार्यो पश्यदातुरान् अहो ते हे पुत्रा अहो हे पुत्रकायूयम् अस्मदर्थेति दुःखदा आत्मा वै प्राणिनां श्रेष्ठ स्तमनादृत्यमत्पराः एतदेवे सत्शिष्ये कर्तव्यं गुरुनिष्कृतं यद्वे विशुद्धभावेन सर्वार्थात्मार्पणं गुरो तुष्टोऽहं भूते श्रेष्ठ सत्यासन्तु मनोरथा छन्द्यांसि यातयामानि भवन्त्यपरत् इत्थं विधान्यनेकानि वसतां गुरुवेश्मसु गुरोरनुग्रहेणैव पुमान्पूर्णप्रशान्ते ब्राह्मणवाच किमस्माभिर्निवृत्तं देवदेव जगद्गुरो भवता सत्यकामेन येषां वासुगुराभूत् यस्यच्छन्दमयं ब्रह्म देहापरं विभो श्रेयसां तस्य गुरुस्वभासोऽत्यन्तविडम्बनं यज श्रीमद्भागवते महापुराणे पारमहंससंहितायां दशमस्कन्धत्रादे श्रीरामचरिते शीतितमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम् ओं नमो भगवते वासुदेवाय एकाशीतितमोऽध्यायः श्रीशुकवाच सहितं द्विजमुख्येन सह संकथयन् हरि सर्वभूतमनोविज्ञस्मे मानवाचतं ब्रह्मण्यो ब्राह्मणं कृष्णो भगवान् प्रहसन् प्रियं प्रेम्णा निरीक्षणेनैव प्रेक्षन् खलु सदां गतिः श्रीभगवानुवाच किमुपायेन मानितं ब्रह्मन् मे भवता गृहात् अन्यप्युपार्तं वक्ते प्रेम्णा भूर्येव मे भवेत् भूर्यप्यभक्तो परतं न मे तोषाय कल्पते पत्रं पुष्पं फलं तोयं यो मे भक्त्या पृच्छति तदा भक्तभयतमश्नामि प्रेतात्मनः इत्युक्तोऽपि द्विजस्तं मे पीडितपते श्रिया पृथक् प्रसूतिं राजन् न प्राय सदवाङ्मुखः सर्वभूतात्मदक् साक्षात् तस्यागमनकारणं विज्ञाया चिन्तयन्नायं श्रीकामो मा भजत्पुरा पत्न्या पतिव्रतायास्तु सखा प्रियचिकीर्षया प्राप्तो मामस्य दास्यामि सम्पदो मर्तदुर्लभाः इत्थ वचन्तवसनात् चीरबद्धान् द्विजन्मनः स्वयं जहार किमिदम् इति पृथुकतण्डुलान् नन्वे तदुपनीतं मे परमप्रीणनं सखे तर्पयन्तङ्गमां विश्वमेते पृथुकतण्डुला इति मुष्टिं सकृज्जग्ध्वा द्वितीयां जग्धुमादधे तावत् श्रीर्जगृहे हस्तं तत्परा परमेष्ठिना एतावतालं विश्वात्मन् सर्वसम्पत्समृद्धये अस्मिन् लोके तथावस्मिन् पुंसस्त्वत्तोषकारणं ब्राह्मणस्त्वां तु रजनीम् उषित्वा च तमन्दिरे भुक्त्वा पीत्वा सुखं मेने आत्मानं स्वर्गतं यथा स्वभूते विश्वभावेन स्वसुखेनाभिवन्दितः जगामस्वालयं तात पत्न्यनो व्रजनन्दितः स चालब्ध्वा धनं कृष्णान् न तु याचितवान् स्वयं स्वगृहां पीडितो गच्छन् महद्दर्शननिवृतः अहो ब्रह्मण्यदेवस्य दृष्ट्वा ब्रह्मण्यता मया यद्दरिद्रतमो लक्ष्मीम् आश्लिष्टो बिभ्रतोरसि क्वाहं दरिद्रपापीयान् कृष्णश्रीनिकेतन ब्रह्मबन्धुरिति स्माहं वाभ्यां परिरम्भितः निवासदा प्रियाजुष्टे पर्यङ्के भ्रातरो यथा महिष्या विजता श्रान्तो बालव्यजनयस्तया शुश्रूषया परमया पदपादसंवनाद्वि पूजितो देवदेवेन विप्रदेवेन देववत् स्वर्गापवर्गयो पुंसां रसायां भविसम्पदां सर्वसामपि सद्धीनां मूलं तच्चरणार्चनम् अधनोऽयं धनं प्राप्य माद्यनच्चेन मां स्मरेत् इति कारणिको नूनं धनं मे भूरिना ददात् इति तच्चिन्तयन्तः प्राप्तो निजगृहान्तकं सूर्यानलेन्दुसङ्काशैर्विमाने सर्वतो वृतं विचित्रोपवनोद्याने कूजद्विजकुलाकुले प्रोत्फुल्लकुमुदाम्भोज कल्वारोत्पलवारभिः जुष्टं सुलङ्कृते पुंभिः श्रीविश्वहरणाक्षभिः किमिदं कश्यपास्थानं कथं तदिदमित्यभूत् एवं मीमांसमानं तं नरानार्योमरप्रभा प्रत्यगृह्णन् महाभागं गीतवाद्येन भूयसा पतिमागतमाकर्ण्य पत्न्यो दर्शादिसम्भ्रमा निश्चक्रामगृहात् तूर्णं रूपिणी श्रीटबालयात् पतिव्रता पतिं दृष्ट्वा प्रेमोत्कण्ठा सुलोचना मीलिताक्षणनाद्बुद्ध्या मनसा परिसस्वजे पत्नीं वीक्ष विस्मरन्तीं देवीं
वैमानकीमिव दासीनां निष्कण्ठीनां मध्ये भ्रान्तिं सविस्मितः प्रीतः स्वयं तया युक्तः प्रविष्टो निजमन्दिरं मणिस्तम्भसदो वेदं महेन्द्रभवनं यथा पयाभेन निवासय्यदान्तारत्नपरिच्छदा पर्यङ्का हेमदण्डानि चामरव्यजनानि च आसनानि च हेमानि मृदुपस्फुरणानि च मुक्तादामविलम्बीनि वतानानि तवन्ति च स्वच्छस्फटिककुड्येषु महामारकतेषु च रत्नदीपाभ्राजमाना ललना रत्नसंयुता त्रैलोक्य ब्राह्मणस्तत्र समृद्धि सर्वसम्पदां तर्कयामास निर्वग्र्य स्वसमृद्धिमहेतुकीं नूनं वते तन्मनदुर्भगस्य सस्वदरिद्रस्य समध्यहेतु महाविभूतेरवलोकतोऽन्यो नैवोपपद्यते दुत्तमस्य नन्वब्रुवाणदशदे समक्षं याचष्णमे भूर्यपि भूरिभोजः पर्जन्यवत्य स्वमीक्षमाणो दाशार्हकाणां वृषभसकामे किञ्चित् करोत्वरपि यत्स्वदत्त्वं स्यात्कथं फल्गुविभूरिवारे मयोपनीतां पृथुकैकमष्टिं प्रत्यगृहीतप्रीतियुतो महात्मा तस्यैव मे स्वरथसख्यमेत्री दास्यं पुनर्जन्मनिजन्मनि स्यात् महानुभावेन गुणालयेन विसर्जितस्तत्पुरुषस्य प्रसङ्ग भक्ताय चत्रा भगवान् सम्पदो राज्यं विभूतिर्न समर्थयत्वत यदीर्घबोधाय विचक्षणस्वयं पश्यन्नपातं धनिनां महोद्भवं यत्थं विवसतो बद्ध्या भक्तोऽतीव जनार्दने विषयाञ्जायात्यक्षन् बहुजे न्यातिलम्पट तस्वै देवदेवस्य हरेर्यज्ञपते प्रभो ब्राह्मणा प्रभो देवं न तेभ्यो विद्यते परम् एवं स विप्रो भगवात्सहत्यदा दृष्ट्वा सौहृत्य रजितं पराजितं तद्ध्यानवेगोद्ग्रथितात्मबन्धनस्तद्धामलेवे चरितं सदां गतिम् एतद्ब्रह्मण्यदेवस्य श्रुत्वा ब्रह्मण्यतां नरः लब्धभावो भगवती कर्मबन्धाद् विमुच्यते जयश्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धोत्तरार्धे पृथुकोपाख्यानं नाम 81तमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नर संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्।